वंदे गुरुपद्द्वंदम भक्तबिंदुसमन्वितम् श्रीचैतन्य प्रभु वंदे नित्यानंदसहोदितम् श्रीनंदनंदन वंदे राधिका चरणोदयम् गोपीजन समयुक्तम बिंदावनम मनोहरम वांछाकल्पतरुवश्य कृपा सिंधुभ्यवच पतितानं पावनेभ्यो वैष्णवेभ्यो नमो नमः मूकं करोति वाचालं पंगुं लंघयतिगिरं यत्कृपातमहं वंदे परमानंदमाधव वृंदावन तुलसीदेव वै पिया वै केशवश्च कृष्णभक्तिपदे देवी सत्वत्वयी नमो नमः नारायण नमस्कृत नरं चैव नरोत्तमं देवीं सरस्वती व्यासं ततो जयो मुदीरे संकीर्तने कृष्ण कथोपदेशे गौरीपत्रस्य प्रकाशने च सदानुरक्त गुरुभक्तियुक्तो भक्ति प्रमोदाक्ष जगोद्वरुण्यो धैयम् सदा परिभवग्नमविष्टदुहम् तेथास्पदम् शिव विरंचन तम् शरण्यम् वीतात्तिहम् पुनतपाल भवद्दीपूतम् वंदे महापुरुषते चरणारविन्दम् यत्पादपल्लवनखचन्दमणिच्छटाया विस्फुरजित किमपि गोपवधूष्वदर्श पूर्णानुरागरस सागर सारमूर्ति साराधिकामयी कदा कृपा करो श्री कृष्ण चैतन्य प्रभु नित्यानंद सियाद्वैत गदाधर शिवसादि गौर भक्तबिंद हरे कृष्ण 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 हरे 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 राम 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 हरे। आजानुलंबित भुजो कनकावदातु संकेतनैकवितरो गमलायुताक्ष विशाम्बरो द्विजवरो जुगधर्मपालो वंदे जगत्प्रियकरो करुणावतारो हरे कृष्ण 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 हरे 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 राम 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 हरे। नमामि गंगे तव पाद पंकजं सुरासुरैर्वंदितो दिव्यरूपं भुक्तिं च मुक्तिं च ददासिनित्यं भावानुरूपेण सदा नरानां गंगातरंगरमणीयजटाकलापं गौरी निरंतर विभूषित वाम भागम नारायणो प्रियमनंग मदापहारम वाराणसीपुरपति भजवीशनाथम वागीशजस्य वदने लक्ष्मीर्जस्य च वक्षसि यस्यास्ति हृदय संभिः तं नृसिंहमहं भजे। हरे कृष्ण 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 हरे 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 राम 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 हरे हरे।
श्री गीता ध्यानम ओम पार्थायो प्रतिबोधिताम भगवता नारायणेन स्वयं व्यासेन ग्रथितं पुनर्मुनिना मध्यम महाभारतम् अद्वैतामृतवर्षीणम् भगवती अष्टादशाध्यायिनीम् अम्बोस्तम् अनुसन्दधामि भगवद्गीते भवेद्वेषिणीम् नमोस्तु ते व्यासो विशालबुद्धे फुल्लारविन्दायतो पत्रनेत्र येन त्वया भारततैलपूर्णः प्रज्वलितो ज्ञानमयः प्रदीपः प्रपन्नो पारियातायो तत्रो वेत्रैकपानये ज्ञानमुद्रायो कृष्णायो गीतामृतोद्धुहे नमः सर्वोपनिषदो गावो दुग्ध्वा गोपालनन्दनः पार्थो वत्सः सुधीरभक्त्या दुग्धं घृतामृतं महत् वसुदेवसुतं देवं कंसोचानुरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं भीष्मो द्रोणो तटा जयद्रथजला गन्धारो नीलोत्पला शल्लो ग्राहोवती कृपेण वहनीकर्णेन विलाकुला अश्वत्थमो विकीर्ण घोरो मकरा दुर्योधनावर्तिनी सोत्तीर्णा खलु पांडवैरनो नदी कैवर्तकः केशवः परासर्यो वचः सरोजो ममलं गीतार्थो गन्धोत्कटं नानाख्यानो को केशरम् हरि कथा संबोधना बोधितम् परासर्यो वचः सरोज ममलम् गीतार्थो गन्धोत्कटम् नानाख्यानो को केशरम् हरि कथा संबोधना बोधितम् लोके सज्जनो षठोपदै रहो रह पिपीयमानं मुदा भूयाद् भारतपङ्कजं कलिमल प्रधंसि न श्रेयसे मूकं करोति वाचालं पङ्गुं लङ्घयति गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवं शान्ताकारं भजगशयनं पद्मनाभं सुरेशं विषाधारं गगनसदृशं मेघवर्णं शुभंगं लक्ष्मीकांतं कमलनयनं योगीभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं यं ब्रह्मा वरुणेन्द्ररुद्रमरतः स्तुन्वन्ति दिव्यैस्तवैर्वेदैश्वाङ्गपदक्रमोपनिषदैर्गायन्ति यं सामगः ध्यानावस्थिततद्गतिन मनसा प्रस्वन्ति यं योगिना यस्यान्तं न विदुः सुरासुरगणा देवाय तस्मै नमः श्री श्री गीता महात्म्यम् गीता शास्त्रमिदं पुण्यम् य पठेत् प्रयतः उपमानो विष्णुः पदम् अवाप्नोति भयो शोकादिवर्जितः गीताध्यायनशीलस्य प्राणायाम परस्य च नैव सन्ति हि पापानि पूर्वजन्म कृतानि च
मलो निर्मोचनं पुंसाम जलस्नानं दिने दिने शकित गीतांबसी स्नानं संसारु मलनाशनं गीता सुगीता कर्तव्या किमन्नै शास्त्रविस्तरै या स्वयं पद्मनाभसु मुखो पद्माद् विनिश्रिता भारतामृतो सर्वस्यं विष्णुर्भक्तात् विनिश्रितं गीता गंगोदकं पीत्वा पुनर्जन्मो न विद्वते सर्वोपनिषदो गावो दुग्धा गोपालनन्दनः पार्थो वत्सः सुधीरभोक्ता दुग्धं गीतामृतं महत् एकं शास्त्रं देवकी पुत्रो गीता मेको देवो देवकी पुत्र एव एको मंत्रहस्तस्य नामानि जानी कर्माप्येकं तस्यो देवस्य सेवा एकं शास्त्रं देवकी पुत्र गीतम् एकं शास्त्रं देवकी पुत्र गीतम् एको देवो देवकी पुत्र एव एको मंत्रहस्तस्य नामानि जानी कर्माप्येकं तस्यो देवस्य सेवा तमेव माता च पिता तमेव तमेव बंधुश्च सखा तमेव तमेव विद्यां द्रविणं तमेव तमेव सर्वं मम देव देव तमेव माता च पिता तमेव तमेव बंधुश्च सखा तमेव तमेव विद्वां द्रविणं तमेव तमेव सर्वं मम देव देव गंगा गीता च सावित्री सीता सत्ता पतिव्रता ब्रह्मबलिर्ब्रह्म विद्वा त्रिसंध्यां नित्यगोहिनी अर्धमात्तचिदानन्द्या भवग्नी भ्रान्तिनाशिनी वेदत्रयी परानन्दा तत्तार्थो ज्ञानमञ्जरी गंगा गीता च सावित्री सीता सत्ता पतिव्रता ब्रह्मबलिर्ब्रह्म विद्वा त्रिसंध्यां नित्यगोहिनी अर्धमात्रचिदानन्द्या भवग्नी भ्रान्तिनाशिनी वेदत्रयी परानन्दा तत्त्यार्थो ज्ञानमञ्जरी गंगा गीता च सावित्री सीता सत्या पतिव्रता ब्रह्मबलिर्ब्रह्म विद्वा त्रिसंध्यां नित्यगोहिनी अर्धमात्रचिदानन्दा भवग्नी भ्रान्तिनाशिनी वेदत्रयी परानन्दा तत्त्यार्थो ज्ञानमञ्जरी अथो श्रीमद्भगवद्गीतासु उपनिषत्सु प्रथमोऽध्यायः प्रारम्भः अर्जुनो विषादयोगो धृतराष्ट्रो वाच धर्मक्षेत्रे कुरुक्षेत्रे समो वेता जुजुत्सवः मामकः पाण्डवाश्चैव किं कुर्वो तत्संजय संजय उवाच दृष्ट्वा तु पाण्डवानेकं बूढं दुर्योधनहस्तदा आचार्यम् उपसंयम्य राजावचनम् अबुवृत् पश्यैत्वं पाण्डुपुत्राणाम् आचार्यो महतीं च मुं बूढां द्रुपदपुत्रेण तव शिष्येण धीमता अत्रो शुरा महेश्वासा भीमार्जुन समायुधि जुजुधानो विराटस्य द्रुपदस्य महारथः धृष्टो केतुश्चिकीतानः काशीराजश्च वीर्यवान् पुरुजीत कुंती भोजस्य शैवश्च नरपुंगवः जुधामनुश्च विक्रांतो उत्तमौजाश्च वीर्यवानो सौभद्रो द्रौपद्याश्च सर्वो एव महारथः अस्माकं तु विशिष्टाजे तान् निबोधो द्वियोत्तमो
नायोका ममो सैन्यस्य संज्ञार्थं तानो बब्रिमेते भवानो भीष्मस्य कर्णस्य कृपस्य स्मृतिंजयोः अश्वत्थमाभिकर्णस्य सौमो दत्तिस्तथैव च अन्ये च बहवः सूरा मदर्थे त्यक्तजीवितः नानाशस्त्रपहारणः सर्वे युद्धो विशारदः अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं तु इदं एतेषां बलं भीमाभिरक्षितं अयोनेषु च सर्वेषु यथाभागम् अवस्थितः भीष्मो मेवाभिरक्षन्तु भवन्तो सर्व एव हि तस्य संजयन हर्षं कुरु विद्धः पितामह सिंहनादं विनोदच्चै संख्यं दद्मो प्रतापवान् ततो संख्याश्च वीर्यश्च प्रणवानोकगोमुखः सहसैवाभ्योहन्यन्तो स शब्दोस्तुमुलो अभवत् ततो सेतुर्हयुक्ते महती स्वानंदे स्थितौ माधवः पांडवश्चैव दद्मौ शंखौ प्रददमतु पांचजन्म ऋषिकेशो देवदत्तं धनंजयोः पौंड्रं दद्मौ महासंख्यं भीमकर्मा बृकोदरः अनंत विजयं राजा कुंती पुत्रो युधिष्ठिरः नकुलः सहदेवस्य सुघोषो मणिपुष्पकौ काश्यस्य परमेश्वासः श्रीखंडी च महारथः धृष्टद्युम्नो विराटस्य सात्त्वकीश्चापराजितः द्रुपदो द्रौपद्याश्च सर्वशः पृथिवीपते सौभद्रश्च महाबाहु संख्यानु दद्मु पृथक् पृथक् सघोषो धार्तो राष्ट्रानां हृदयानि व्यदारयत् नभश्च पृथिवीं चैव स्तुमुलो व्यानुनादयन् अथो व्यवस्थितानो दृष्ट्वा धातो राष्ट्रानु कपिध्वजः प्रवृत्ते शस्त्रसंपाते धनुरुद्दम पांडवः ऋषिकेशं तदा वाक्यं इदं माहो महीपते अथो व्यवस्थितानो दृष्ट्वा धातो राष्ट्रानु कपिध्वजः प्रवृत्ते शस्त्रसंपाते धनुरुद्दम पांडवः ऋषिकेशं तदा वाक्यं इदं आहु महीपते से अर्जुन वाच सेनयोरुभयोर्मध्ये रथं स्थापयो मेऽच्युत यावत् एतानो निरीक्षे अहं यद्धु कामानो अवस्थितानो क्वैर्मया सहो यद्यव्यम् अस्मिनो रणसमुद्यमे जोत्सो मानानो अवेक्षे अहम् य एते अत्र समागतः धार्तो राष्ट्रस्य दुर्बुद्धेर् युद्धे प्रिय चिकित्सवः संजय वाच एवं उक्तो ऋषिकेशो गुडाकेशेन भारतो सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमं भीष्मद्रोणो प्रमुखतः सर्वेषाञ्च महीक्षितम् उवाचो पार्थो पश्वेतानो समुभितानो कुरुण इति तत्र अपश्यत् स्थितान् पार्थः पितृणाथो पिता महानो आचार्यानो मातुलानो भात्रीनो पुत्रानो पौत्रानो सखींस्तथा शशुराणो सुहृदश्चैव सेनयोरुभयोरपि तानो समीक्षो
शकुन्तेयः सर्वानुबन्धून् अवस्थितान् कृपया परयाविष्टो विषीदन्तनिदम् अवब्रीत् तानो समीक्षो शकुन्तेयः सर्वानुबन्धून् अवस्थितान् कृपया परयाविष्टो विषीदन्निदम् अवब्रीत् से अर्जुन वाच दृष्टे मम सज्जनम कृष्ण जुजुस्सुम समुपस्थितम सिदन्ति मम गात्राणि मुखम च परिशुष्वति बेपोथुश्च शरीरे मे रोम हर्षश्च जायते गांडीवम संशति हस्त्यात् त्वकोच्चैव परिदह्यते न च शक्नोमि अवस्थातुम् भ्रमोति वो च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयो अनुपश्यामि हत्वा सज्जनमाहवे न कांखे विजयं कृष्ण न च राज्यं सुखानि च किं नो राज्येन गोविन्दो किं भोगैर्जीवितेन वा येषामर्थे काङ्क्षितं नो राज्यं भोगः सुखानि च त इमे अवस्थिता युद्धे प्राणंस्त्यक्ता धनानि च आचार्यः पितरः पुत्रास्तथैव च पितामहः मातुलः ससुरः पौत्रः शाल्यः सम्बन्धिनस्तथा एतान्न हन्तुमिच्छामि भ्रातो योऽपि मधुसूदन अपि त्रैलोक्य राजस्य हेतः किं नु महि कृते एतानो न हन्तुमिच्छामि घ्नातो योऽपि मधुसूदन अपि त्रैलोक्य राजस्य हेतः किं नु महि कृते निहत्तो धातो राष्ट्रानो न का प्रीतिः सात् जनार्दनो पापो मेवाश्रयेत् अस्मानो हत्वैतानु आततायिनः तस्मात् नार्हा वयं हन्तुं धातु राष्ट्रानो सबान्धवानो सज्जनं हि कथं हत्वा सुखिनः स्वां माधव यद्यपि एते न पश्यन्ति लोभो अपहृतो चेतसः कुलक्षयकृतं दोषं मित्रद्रोहे च पातकं कथं न ज्ञेयम् अस्माभिः पापाद् अस्मान् निवर्तितुं कुलक्षयकृतं दोषं प्रपश्यद्भिर्जनार्दनो कुलक्षये प्रणश्यन्ति कुलो धर्मः सनातनः धर्मे नष्टे कुलं कृष्णम् अधर्मो अभिभवति उतो अधर्माभिभवात् कृष्णो प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वार्षेयो जयति वर्णशङ्करः शङ्करो नरकायैव कुलज्ञानं कुलस्य च पतन्ति पितरो हि येषां लुप्तो पिण्डोदकक्रियाः दोषैरेतैः कुलज्ञानं वर्णशङ्करकारकैः उत्साद्दन्ते याति धर्मः कुलो धर्माश्च शाश्वतः उत्सन्नो कुलो धर्मानां मनुष्यानां जनार्दनो नरके अनियतं वासो भवति इति अनुशुश्रुमो अहोबतो महत्पापं कर्तुं व्यवोषिता वयं यद्राज्यो सुखलोभेन हन्तुं सज्जनमुद्धता यदि माम् अप्रतिकारम् अशस्त्रं शस्त्रपाणयोः धार्तो राष्ट्रारणे हन्नुः स्तन्मे क्षमतरं भवेत् सञ्जयुवाच एवम् उक्त्वा अर्जुनः शङ्खे रथोपस्थो उपाविशत्
Visrijo sasaram chapam shoko sanvigno manasaha. Om tat sat iti simad bhagavad gita su upanishatsu brahmo vidvayam yogo shastre krishna arjuna sangvade arjuno vishad yogo namo prathamo adhyayah samaptah atho simad bhagavad gita su Upanishatsu dityo adhyayah prarambha sankho yogah sanjayovacha tam tatha kripaya vistam asru purnakyulekshanam visidantamidam vakyam uvacho madhusudanah se bhagavan vacha kutastva kasmalamidam visame samupasthitam Anarjo justam asargyam akirti karam arjuno Kraibhyam masmogam aparto Naitats tai upapadati Khudram hridayadurbalyam Tektottishta parantapo Se arjuno vaja Katham bhisma maham sankhe Dronanjo madhusudano Ishuvihi prati jatswami pujarha varishudano guru nahatva hi mahanubhavano sreyo bhaktum bhaksham apiholoke hatvartho kamangstu guru nihaivo bhunjiyo bhogano rudhiro pradigdhano na chaitat vidmaha Katoranno gariyo yadba jayemo jadiba no jayeyu janevo hatva no jijivisamo ste avasthitaha pramukhe dhartorashtaha karpanno doso apohato sabhavaha prikshami tvam dharmo sangmood chetaha Yasreyaha satnischitam bruhitan me sishoste aham swadhimam twangprapanyam nahi prapaswami mamapanudvat chokam nahi prapaswami mamapanudvat jachokam muchoshanam indriyanam Abappo bhumabo sapatnamirdham rajyam suranam upi chadipatyam sanjayovacho evam uktva rishikesham gudakishah parantapo najatso iti govindam uktva tushim babhuvah tamuvacho rishikesah Prahasanneva bhārata senayo rupayor madhe vishidantam idam vachah tamu vacharishi keshah Prahasanneva bhārata senayo rupayor madhe vishidantam idam vachah Sri Bhagavan vacha asachyano anvasvachyastvam Pragyavadangsya bhāsase gata suno gata sungsya nanu sachanti panditaha natu evaham yatu nasam natvam neme janadipaha nachaivo na bhavishvamaha sarve vayamataho param Dehino asmin yatha dehe kaumaram jovanam jara tatha dehantara paptir dhirahastatro namuyati matras parshastu kanteyo shitoshno shukho dukshada agama paino anistvangstang titikshosho bharato Matras parshas tu kanteyo shitoshno sukho dukshadaha agama paino
अनित्वहास्त्वाम तितिक्षस्य भारतो यं हि न व्याथयन्ते ते पुरुषं पुरुषर्षव शमो दुःखशूकं धीरं सो अमृतत्वाय कल्पते नाशतो विद्यते भावो नाभावो विद्यते शतः उभयोरपि दृष्ट्वान्तस्तु अनयोस्तत्तदर्शिभिः अविनाशी तु तद्विद्धि येनो सर्वमिदं ततं विनाशम् अव्ययस्वास्यो न कश्चित् कर्तुमर्हसि कर्तुम् अविनाशी तु तद्विद्धि येनो सर्वमिदं ततं विनाशम् अव्ययस्वास्यो न कश्चित् कर्तुमर्हति अन्तोऽन्त इमे देहा नित्यशोक्तः शरीरिणः अनाशीन प्रमेयस्य तस्माद्युद्धस्य भारतो य एनं वेत्ति हन्तारं यश्चैनं मन्नते हतम् उभौ तौ न विजानीतो नायं हन्ति न हन्नते न जयते म्रियते वा कदाचिन् नायं भूत्वा भविता वा न भूयः अजो नित्यः शश्वतो अयं पुराणो न हन्नते हन्नमाने शरीरे वेदा विनाशीनं नित्यं य एनम् अजमव्ययम् कथं स पुरुषः पार्थो कङ्घातयति हन्तिकम् वासांसि जीर्णानि यथा विहायो नवानि गृह्णाति नरोऽपराणि तथा शरीराणि विहाय जीर्णानि अन्यानि संयाति नवानि देहि नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावकः न चैनं क्लेदयन्ति अपो न शोषयति मारतः अच्छेद्यो अयम् अद्दाज्यो अयम् अक्लेद्यो अश्यस्य एव च नित्यः सर्वो गतः स्थानो रचलो अयम् सनातनः अव्यक्तो अयम् अचिन्तो अयम् अविकार्यो अयमुच्यते तस्मादेवं विदित्वैनं नानु शोचितुमर्हसि अथोच्चैनं नित्यजातम् नित्यं वा मन्नसे मृतं तथापि त्वं महाबाहो नैवं शोचितुमर्हसि यातस्य हि ध्रुवो मृत्युर्ध्रुवं जन्म मृतस्य च तस्मात् अपरिहार्यार्थे न त्वं शोचितुमर्हसि अव्यक्तादीनि भूतानि व्यक्तो मध्यानि भारत अव्यक्तो निधनान्येव तत्रोका परिवेदना आश्चर्यवत् पश्यति कश्चिदेनम् आश्चर्यवद् वदति तथैव चान्यः आश्चर्यवत् चैन्यमन्यः शृणोति श्रुत्यापि एनं वेदो नश्चैव कश्चित् देही नित्यम् अवद्व अयम् देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि सधर्मम् ओपि चावेक्षो न विकम्पितुमर्हसि धर्माद्धि युद्धात् श्रेयो अन्यत् क्षत्रियस्य न विद्यते यदृच्छा चोपपन्नं सर्गदारम् अपावृतं सुखिणः क्षत्रियः पार्थो लभन्ते युद्धमीदृशम् अथोचेत् त्वम् इमं धर्मं सङ्ग्रामं न करिष्यसि ततो स्वधर्मं कीर्तिं च हित्वा पापम् अवाप्स्यसि अथोचेत् त्वम् इमं धर्मं संग्रामं न करिष्यसि ततो स्वधर्मं कीर्तिं च हित्वा पापम् अवाप्स्यसि अकीर्तिं चापि भूतानि
कथयिष्यन्ति ते अव्ययम् संभावितस्य चाकीर्तिर्मरणाद् अतिरिच्यते भयादरणात् उपरतं मंसन्ति त्वं महारथः येषां च त्वं बहुमतो भूत्वा यस्सि लाघवम् अब्बाच्यो बादंश्चो बहुनो बदिष्वन्ति तवाहितः निन्दन्तहस्तवो श्यामर्थं ततो दुःखतरं नु किं हतो वा प्राप्सोऽसि सर्गं जित्वा वा भक्ष्यसे महिं तस्माद् उत्तिष्ठ कुन्तेयो युद्धायो कृतनिश्चयोः सुखो दुःखेशमे कृत्वा लाभालाभौ जयाजयौ ततो युद्धायो जुज्जस्व नैवं पापम् अवाप्स्यसि एषा ते अभिहिता साङ्ख्ये बुद्धि बुद्धियोगे तु इमं शृणु एषा ते अभिहिता साङ्ख्ये बुद्धिर्योगे तु इमं शृणु एषा ते अभिहिता साङ्ख्ये बुद्धिर्योगे तु इमं शृणु बुद्ध्या युक्तो यया पार्थो कर्मबन्धं प्रहस्यसि एषा ते अभिहिता साङ्ख्ये बुद्धिर्योगे तु इमं शृणु बुद्ध्या युक्तो यया पार्थो कर्मबन्धं प्रहास्यसि नेहाभिक्रमनाशोऽस्ति प्रत्यवयो न विद्वते सल्पम् ओपि अस्य धर्मस्य त्रयते महतो भयात् व्यवसायात्मिका बुद्धिरेकेह कुरु नन्दनो बहुशाखा हि अनन्ताश्च बुद्धयो अव्यवसायिनम् जमीमं पुष्पितं वाचं प्रवदन्ति अविपश्चितः वेदो वादरतः पार्थो नान्यदस्ति इति वादिनः कामात्मनः सर्गपरा जन्मकर्मफलप्रदां क्रियाविशेषबहुलां भोगैसर्जगतिं पति भोगैसर्ज प्रसक्त्यानां तयापो हतो चेतसां व्यवसायात्मिका बुद्धिः समाधौ न विधीयते त्रैगुण्यो विषया वेदा निस्त्रैगुण्यो भवार्जुनो निर्द्वन्द्वो नित्यो सत्त्वस्थो निर्जोगो क्षेम आत्मवानो जावानर्थो उदोपाने सर्वतः संप्लुतोदके तावानो सर्वेषु वेदेषु ब्रह्मणस्य विजानतः कर्माण्ये बाधिकारास्ते मा फलेषु कदाचन मा कर्म फलहेतुर्भूमास्ते सङ्गोऽस्तु अकर्मणि योगस्थः कुरु कर्माणि संयम त्यक्ता धनञ्जयो सिद्धि असिद्धो समो भूत्वा समत्वं योग उच्यते दूरेण हि अवरं कर्म बुद्धि योगाद् धनञ्जयो बुद्धौ शरणमिच्छ कृपणः फलहेतवः बुद्धि युक्तो जहाति हो उभे सुकृत दुष्कृते तस्माद् योगायो जुज्जस्य योगः कर्मसु कौशलम् कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मुनीषिणः जन्मबन्धो विनिर्मुक्तः पदं गच्छन्ति अनामयं जदाति मोहकलिलं बुद्धिर्व्यतितरिष्यति जदाति मोहकलिलं बुद्धिर्व्यतितरिष्यति तदा गन्तासि निर्वेदम् श्रुतव्यस्य श्रुतस्य च श्रुतिविप्रतिपन्याते यदा स्थास्यति निश्चला
समाधौ अचला बुद्धि स्तदा योगम अवाप्सि। श्री अर्जुन वाच स्थितो प्रज्ञस्य का भाषा समाधिस्तस्सो केशवो स्थितोधिः किं प्रभासेत किमासित ब्रजत किं। श्री भगवान वाच प्रजोहाति यदा कामानो सर्वानुपर्थो मनोगतानो आत्मन्नेवात्मना तुष्टः स्थितो प्रज्ञस्तदुच्यते दुःखेषु अनद्विघ्नमनः सुखेषु विगतस्पृह वितराग भय क्रोधः स्थितोधीर्मुनिरुच्यते। यः सर्वत्राननभिस्नेह तत्तत् प्राप्यो शुभाशुभं नाभिनन्दन्ति न दृष्टि तस्य प्रज्ञा प्रतिष्ठिता। यः सर्वत्राननभिस्नेह स्तत्तत् प्राप्य शुभाशुभं नाभिनन्दन्ति न दृष्टि तस्य प्रज्ञा प्रतिष्ठिता। यः सर्वत्रान् अभिस्नेहस्तत्तत् प्राप्य शुभाशुभं नाभिनन्दन्ति न दृष्टि तस्य प्रज्ञा प्रतिष्ठिता। यदा संहरति चायं कुर्मो अंगान्निव सर्वशः इन्द्रियान्येन्द्रियार्थेभ्यो स्तस्यो प्रज्ञा प्रतिष्ठिता। विषया विनिवर्तन्ते निराहारस्वदेहिनः रसो वर्यं रसोपास्यो परं दृष्ट्वा निवर्तते। जततो हि योऽपि कुन्तेयो पुरुषस्य विपश्चितः इन्द्रियाणि प्रमाथिनि हरन्ति प्रसवं मनः तानि सर्वाणि संयम्यो युक्तो अशीतमत्परः। वशे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता। धयतो विषयाणपुंसः संगस्तेषु उपजायते संज्ञात् संजायते कामः कामात् क्रोधो अभिजायते क्रोधात् भवति सन्मोहो सन्मोहात् स्थितिविभ्रमः। स्थितिविभ्रंश बुद्धिनाशो बुद्धिनाशात् प्रणश्यति क्रोधात् भवति सन्मोहो सन्मोहात् स्थितिविभ्रमः। स्मृतिभंशाद् बुद्धिनाशो बुद्धिनाशात् प्रणश्यति रागोद्देशो वियुक्तैस्तु विषयान् इन्द्रियश्चरन् आत्मोवश्यैर्विधेयात्मा प्रसादम् अधिगच्छति। प्रसादे सर्वदुःखानां हानिरसो उपजायते प्रसन्नचेतस हि आशु बुद्धिः पर्यवतिष्ठते। नास्ति बुद्धिरयुक्तस्य न चायुक्तस्य भावना न चाभावयतः शान्तिरशान्तोश्च कुतः सुखम्। नास्ति बुद्धिरयुक्तस्य न चायुक्तस्य भावना न चा अभावयतः शान्ति रसान्तोश्च कुतः सुखम्। इन्द्रियाणां हि चरतां जन्मनो अनुविधीयते तदस्य हरति प्रज्ञां वायुर्नाभोमिवाम्बसि। तस्माद्यजसो महाबाहो निगृहीतानि सर्वशः इन्द्रियाणि इन्द्रियार्थेभ्यः स्तस्य प्रज्ञा प्रतिष्ठिता। यानि सा सर्वभूतानां तस्यां जागृति संयमी यस्यां जागृति भूतानि सनिशा पश्यतो मुने। आपूर्यमानम् अचलं प्रतिष्ठम् आपूर्यमानम् अचलप्रतिष्ठम् समुद्रमापः प्रविशन्ति यद्वत् तद्वत् कामायं प्रविशन्ति सर्वे
शांतिम अपनोति न काम कामी विहायो कामानो यः सर्वानो पुमांश्चरति निस्पृह निर्ममो निरहंकारः शांतिम अधिगच्छति एषा ब्राह्मी स्थितिः पार्थो नैनां प्राप्यो विमुह्यति स्थित्वास्याम् अन्तकालयोऽपि ब्रह्म निर्वाणं मृच्छति ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे साङ्खोयोगो नाम द्वितीयोऽध्यायः समाप्तः अथो श्रीमद्भगवद्गीतासु उपनिषत्सु तृतीयो अध्यायः प्रारम्भः कर्मयोगः श्री अर्जुन उवाच जायसि चेत् कर्मणहस्ते मता बुद्धिर्जनार्दन तत्किं कर्मणि घोरे मां नियोजयसि केशव जायसि चेत् कर्मणहस्ते मता बुद्धिर्जनार्दन तत्किं कर्मणि घोरे मां नियोजयसि केशव वैमिश्रेण्येव वाक्येन बुद्धिं मोहयसीव मे तदेकं वदो निश्चित्त येन श्रेयो अहम् आप्नुयाम् श्री भगवान् वाच लोके यस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नघ ज्ञानयोगेन संख्यानां कर्मयोगेन योगिनां न कर्मणां मनारम्भ्यात् नैष्कर्मं पुरुषमश्नुते न च संन्यासनाद्देव सिद्धिं समधिगच्छति न हि कश्चित् क्षणमपि यातु तिष्ठति अकर्मकृत् कार्यते हि अवसः कर्म सर्वः प्रकृतिजयगुणैः कर्मेन्द्रियाणि संयम्य य आस्ते मनसा स्मरन् इन्द्रियार्थानुविमूरात्मा मिथ्याचारः स उच्यते यस्तु इन्द्रियाणि मनसा नियम्यारभति अर्जुन कर्मेन्द्रियै कर्मयोगम् असक्तः स विशिष्यते नियतं कुरु कर्म त्वं कर्मो जायो हि अकर्मण शरीरो यात्रापि च ते न प्रसिद्धेद् अकर्मणः यज्ञार्थात् कर्मणो अन्यत्र लोको अयं कर्मबन्धनः तदर्थं कर्म कुन्तेयो मुक्तसङ्गः समाचर सहो यज्ञः प्रजा सृष्ट्वा पुरोवाच प्रजापतिः अनेन प्रसविष्यद्धमेश वो अस्तु इष्टकामधूक् देवानो भावयतानेन ते देवा भावयन्तु वः परस्परं भावयन्तः श्रेयोः परम् अवाप्स्यथ इष्टानो भोगानो हि वो देवा दश्यन्ते योग्यो भावितः त्वैर्दत्यानो अप्रदायैभ्यो यो भुङ्क्ते स्तेन एव स योग्योसृष्टासीनः सन्तो मुच्यन्ते सर्वकिल्विश्वै भुञ्जन्ते ते तु अघं पापा ये पचन्ति आत्मकारणात् अन्यात् भवन्ति भूतानि पर्जन्यात् अन्नसंभवः यज्ञात् भवति पर्जन्यो यज्ञः कर्मसमुद्भवः कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षरसमुद्भवं तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम् एवं प्रवर्तितं चक्रं नानुवर्तयति होय अघायुरिन्द्रिया रामो मोघं पार्थो सजीवति यस्तु आत्मोरतिरेव
Sad Atmo Triptascha Manavaha Atmanneva Cha Santushta Hastasyo Karyam Na Vidvati Naivotasyo Kritenartho Na Krite Neha Kaschano Na Chasyo Sarvabhuteshu Kaschid Artho Vyapasrayaha Tashmat asaktaha satatam karjam karmo samacharo asakto hi acharan karmo paramapnoti purushaha karman naivo hi sangsiddhim asthita janakadayoho loko sangraho mevapi sangpasyan kartum arhasi jajjad acharati sreshtaha Stattad devetaro janaha sayat pramanam kurute lokahas tadanuvartati nami parthasti kartabhyam trishu lokesu kinchano nana vyaptam avaptabhyam bartmo eva cha karmani Yadi hi aham na vartiyam yatu karmani atandritaha mamo bhatmanu vartante manushvaha partho sarvasaha utside shuri me loka na kuryat karma chedaham sankarasya chakarta sham upohanyami mahaprajaha Saktaha karmoni avidyangsho yatha kurvanti bharato kuryat vidyangs tatha shakto chikirsur lokasangraham na buddhi bhedam janayed agyanam karmasanginam joshayet sarvakarmani vidyam yuktaha samacharan Prakritihi kriyamanani gunai karmani sarvasaha ahankara vimuratma karta aham iti mannati tatto vittu mahabaho guno karmo vibhagayoho guna guneshu vartanto iti matta na sajjati prakritir guna sangmudaha sajjanti guna karmasu Tano akrishno vidomandano, krishno vitno vichalayet, mai sarvani karmani, sanyasyad dhatta chetasa, nirasir nirmamo bhutva, yudhasyo bhigato yaraha, jeme matamidam nityam, anuttishtanti manavaha, sradhyavanto, Anosuyanto mucchante teyopi karmabhi jetu etat abhosuyanto nanu tishtanti me matam sarvo gyano bimurangstano vidhi nastano achetasaha sadrisham chestati swasyaha prakritir gyano vanapi Prakritim janti bhutani nigraha king karishvati indriya shendriya swarthe rago desho vyavasthito tayarna vasammagachet tauhi aso paripanthino shreyano swadharmo vigunaha paradharmat sanusthitat swadharmi nidhanam shreyaha paradharmo bhayavaha Se Arjuna vacha athokena prayuktvayam papam charati purushah anichanno pibarseyo baladivo niyojitah Se Bhagavan vacha kamo esho krodho esho rajoguno samudbhavah mahasano mahapapma vidhi enam iho vairinam Dhumena briyate banhir, yathadarsho malena cha, yatholvena brito garvaha, stathatenedam avritam, avritam jnanam etena, jnanena nittavairina, kamarupena kanteya, duspurena analena cha,
इंद्रियाणि मनोबुद्धि रसाधिष्ठानमुच्यते एतैर्विमोहयति एष ज्ञानम् आवृत्त देहिनां त्वस्मात्त्वं इन्द्रियाणि अदौ नियमो भरतर्षभ पापमानं प्रजोहि हि एनं ज्ञानविज्ञाननाशनम् इन्द्रियाणि परान्याहु इन्द्रियेभ्यो परं मनः मनसस्तु परा बुद्धिर्यो बुद्धिः परतस्तु स इन्द्रियाणि परान्याहु रेन्द्रियेभ्यो परं मनः मनसस्तु परा बुद्धिर्यो बुद्धिः परतस्तु स एवं बुद्धिः परं बुद्ध्वा संस्थव्यात्मनमात्मना जहि शत्रुं महावाहो कामरूपं दुरासदम् ओम तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्वायं योगो शास्ते श्रीकृष्णार्जुन संवादे कर्मयोगो नाम तृतीयो अध्यायः समाप्तः। अथो श्रीमद्भगवद्गीतासु उपनिषत्सु चतुर्थोऽध्यायः प्रारम्भः ज्ञानो कर्मो संन्यासयोगः। श्रीभगवानुवाच इमं विवत्सति योगं प्रक्तोवान् अहम् अव्ययं विवसान मनवे प्राहो मनोरीक्षाकवे अवव्रीत् एवं परंपरा प्राप्तमीमं राजर्षयो विदुः सकाले नेह महता योगो नष्टः परन्तप स एवायं मयाते अद्य योगः प्रोक्तः पुरातनः भक्तो योऽसि मे सखा चेति रहस्यं हि एतत् उत्तमं। श्री अर्जुनवाच अपरं भवतु यन्म परं जन्म विवत्सतः कथम् एतत् विजानीयां तमादौ प्रक्तवानिति। श्रीभगवानुवाच बहूनि मे व्यतीतानि जन्मानि तवोचार्जुन तानि अहं वेदो सर्वाणि न त्वं वेत्थो परन्तप। अजो योऽपि सन् अव्ययात्मा भूतानां ईश्वरो योऽपि सन् प्रकृतिं स्वम् अधिष्ठायो सम्भवामि आत्ममायया। यदा यदा हि धर्मस्य ग्लानिर्भवति भारतो अभूत्वानमधर्मस्य तदात्मानं सृजाम्यहं परित्राणाय साधूनां विनाशाय च दुष्कृताम् धर्मो संस्थापनार्थायो संभवामि युगे युगे परित्राणायो साधूनां विनाशाय च दुष्कृताम् धर्मो संस्थापनार्थायो संभवामि युगे युगे। यदा यदा हि धर्मस्य ग्लानिर्भवति भारतो अभ्युत्थानम् अधर्मस्य तदात्मानं सृजाम्यहम् परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मो संस्थापनार्थाय संभवामि युगे युगे। जन्मकर्म च मे दिव्यम् एवं जो वेत्ति तत्ततः त्यक्त्वा देहं पुनर्जन्म नैति मामेति सोऽर्जुन। वितोरागभयक्रोधा मनमया माम् उपाश्रितः बहवो ज्ञान तपसा पूता मद्भावमागतः। वितराग भय क्रोधा मनमया माम् उपाश्रितः बहवो ज्ञान तपसा पूता मद्भावमागतः। जे यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहं ममो वत्मानुवर्तन्ते मनुष्यः पार्थो सर्वशः काङ्क्षन्तः कर्मणां सिद्धिं यजन्त इह देवतः।
क्षिप्रम हि मनुषे लोके सिद्धिर भवति कर्मजा कांखंतः कर्मणां कांखंतः कर्मणां सिद्धिं जजन्तो इहो देवतः क्षिप्रम हि मनुषे लोके सिद्धिर भवति कर्मजा चातुर्वर्णं मया सृष्टं गुणकर्म विभागशः तस्यो कर्तारमोऽपि माम् विद्धि अकर्तरम् अव्ययम् न मां कर्माणि लिप्यन्ति न मे कर्मफले स्पृहा इति मां जो अभिजानाति कर्मभिर्न स बद्धते एवं ज्ञात्वा कृतं कर्म पूर्वैरोऽपि मुमुक्षुभिः कुरु कर्मैव तस्मात्त्वं पूर्वै पूर्वोत्तरं कृतं किं कर्म किम् अकरमेति कवयोऽपि अत्र मोहितः तत्ते कर्म प्रवक्ष्यामि यज्ज्ञात्वा मोक्ष्यसि अशुभात् कर्मणो हि अपि बोद्धव्यं बोद्धव्यं च विकर्मणः अकर्मणश्च बोद्धव्यं गहना कर्मणो गतिः कर्मणि अकर्म या पश्येद् अकर्मणि च कर्म यः स बुद्धिमानो मनुष्येषु स युक्तः कृष्णकर्मकृत् यस्सो सर्वेषमारम्भः कामो संकल्पविवर्जितः ज्ञानाग्निदग्धकर्माणं तमाहु पंडितं बुधा त्यक्त्वा कर्म फलासंज्ञं नित्तो तिप्तो निराश्रयोः कर्मणि अभिप्रवृत्तयोऽपि नैव किञ्चित् करोति स निराशीर्यतोश्चित्तात्मा त्यक्तो सर्वपरिग्रह शरीरं केवलं कर्म कुर्वन्नाप्नोति किल्विषं निराशीर्यतोश्चित्तात्मा त्यक्तो सर्वपरिग्रह शरीरं केवलं कर्म कुर्वन्नाप्नोति किल्विषं यदृच्छालाभो सन्तुष्टो द्वन्द्वातीत विमत्सरः समः सिद्धौ असिद्धौ च कृत्वापि न निबध्यते गतो संगस्य मुक्तस्य ज्ञानावस्थितचेतसः जज्ञायाचरतः कर्म समग्रं प्रविलीयते गतो संगस्य मुक्तस्य ज्ञानावस्थितचेतसः जज्ञायाचरतः कर्म समग्रं प्रविलीयते ब्रह्मार्पणं ब्रह्महोवीर्ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिना दैवमेवापरे यज्ञं योगिनः पर्युपासते ब्रह्माग्नौ अपरे यज्ञं यज्ञेनैवोपयुहति श्रोत्रादीनि इन्द्रियाणि अन्ये संयमाग्निषु जुहति शब्दादीन विषयान् अन्य इन्द्रियाग्निषु जुहति सर्वाणि इन्द्रियकर्माणि प्राणो कर्माणि चापरे आत्मो संयमयोगाग्नौ ज्योति ज्ञानोदीपिते सर्वाणि इन्द्रियकर्माणि सर्वाणि इन्द्रियकर्माणि प्राणो कर्माणि चापरे आत्मो संयमो योगाग्नौ ज्योति ज्ञानोदीपिते द्रव्यो यज्ञस्तपो यज्ञा योगो यज्ञस्तथा परे श्राद्धायो ज्ञानो यज्ञाश्च यतयोः संश्रितवतः अपाने जुहति प्राणं प्राणे अपानं तथा परे प्राणाप्राणो गतिरुद्ध्वा प्राणायामपरायणः अपरे नियताहारः
pranano praneshu juhati sarve opi ete yagyo vido yagyo kshapita kalamasaha yagyo sishtamrito bhujo yanti brahma sanatanam nayam loko asti ajagyasya kuto anyaha kurusattama yagyo sishtamrito bhujo yagyo sishtamrito bhujo janti brahma sanatanam nayam loko asti ajagyasya kuto anyaha kurusattama evam bahuvidha yagya vitata brahmano mukhe karma jana vidhitano sarvanevam gyatta vimokshase evam bahuvidha yagya vitata brahmano mukhe karma jana vidhitano sarvan evam gyatta vimokshase shreyano drubbamaya yagyaj jnana yagya parantapo sarvam karma khilam partho jnane parishamapate tadviddhi panipatena paripashnena sevaya upadikshanti te jnanam jnanena stattva darshinah jajgyatva na punor mohayamevam jashashi pandavo jeno bhutani asheshena dakshashi atmoni athomai opiched osi papebhyo sarvebhyo papakratam sarvam jnano plavennaivo brijinam santarishashi jathai dhansi samiddho agnir bhasmasvat kurute arjuno jathai dhansi samiddho agnir Vashmashyat kuruti arjuno jnanagnihi sarvakarmani Vashmashyat kuruti tatha Nahi jnanena sadisham pavitrami habiddhati Tat svayam yoga saṃsiddhaha kalenātmane vindati Nahi jnanena sadisham pavitrami habiddhati tat svayam yogo saṃsiddhaḥ kalenātmane vindati śraddhāvān labhate jñānam tatparaḥ saṃjitendriyaḥ jñānam labdhvā parām śāntim acirena adhigacchati aggasyāśraddhādhānasya saṃśayātmā vinaśvati nāyam loko asti na paro na sukham saṃśayātmanaḥ aggasyāśraddhādhānasya saṃśayātmā vinaśvati nāyam loko asti na paro na sukham saṃśayātmanaḥ yogo sannyasto karmaṇam jñāno saṃcchinno saṃśayam ātmobantam na karmāṇi nibadnanti dhananjayo yogo sannyasto karmaṇam jñāno saṃcchinno saṃśayam ātmobantam na karmāṇi nibadnanti dhananjayo tasmād avjñāno saṃbhūtam hṛtstam jñānāsīnātmanā chitvainam saṃśayam yogam attiṣṭo uttiṣṭo bhārata om tasat iti śrīmad bhagavad gītāsu upaniṣatsu brahmo vidvāyam yoga śāstre Shri Krishna Arjuna Sangvade Jnano Karmo Sanyasa Yogo Namo Chaturtho Adhyayaha Samaptaha Atho Srimad Bhagavad Gitasu Upanishatsu Panchamo Adhyayaha Karmo Sanyasa Yoga Shri Arjuna Vacha Sanyasam Karmanam Krishna Punar yogancha saṃsasi yachriya etaya rekam tanme bruhi sunischitam Sri Arjuna vacha
sannyasam karmanam krishno punarjoganca sansasi yachreyo etayorekam tanme bruhi sunischitam si bhagavan vacha sannyasaha karma yogascho nisriyaso karau ubhau tayastu karma sannyasat karma yoga visishvati geyaha sa nitya sannyasi yona deshtina kankati nirdondo hi mahavaho sukham bandhat pramuchyate shankho yoga prithagvalaha prabhadanti na panditaha shankho yoga prithagvalaha prabhadanti na panditaha ekam opi asthitaha sammag ubhayor bindati phalam yat shankhai prapate sthanam tad yogairopi gammate ekam shankhancha yogancha yah pashyati sapashyati sannyasastu mahabaho dukkham aptum ayogatah yogo yukto munir brahma nachirena adhigachati sannyasastu mahabaho dukkham aptum ayogatah yogo yukto munir brahma nachirena adhigachati yogo yukto vishuddhatma vijitatma jitendriyah sarvo bhutatmo bhutatma kurvanna pinalippate yogo yukto vishuddhatma vijitatma jitendriyah sarvo bhutatmo bhutatma kurvanna pinalippate naivo kinchit karomiti yukto manneta tattvavit pashyan sennan sprishan jinghan asnan gachan snapan sasan pralapan visrijan grinnan unnishan nimishan api indriyani indriyartheshu vartanta iti dharayan brahmannadhaya karmani sangyam taktva karoti yah lippati na sa papena paddapatra mivambasa brahmanyadhayo karmani sangyam taktva karoti yah lippati na sa papena padmo patra mivambasa kaina manasa buddha kevalairindriyairopi yoginah karma kurvanti sangyam taktva atmo shuddhaye yuktah karma phalam taktva shantim apnoti nashtikim ayuktah kamakarena phale shakto nibaddhate yuktah karma phalam taktva shantim apnoti nashtikim ayuktah kamakarena phale shakto nibaddhate sarvo karmani manasa sanyasyaste sukham vashi navadare pure dehi naivo kurvan nakarayan sarvo karmani manasa sanyasyaste sukham vashi navadare pure dehi naivo kurvan nakarayan na kartitvam na karmani lokasso srijati prabhu na karmo phalo sanyogam svabhavastu pavartate nadatte kasachit papam na chaivo sukritim vibhu agyanena avritam gyanam teno muhyanti yantavah gyanena tu tajagyanam येषां नाशितमात्मनः तेषां आदित्यवज् ज्ञानं प्रकाशयति तत्परं
तद् बुद्धयोः तदात्मानः तन्निष्ठाः तत्परायणः गच्छन्ति अपुनरावृत्तिं ज्ञानो निर्धूतो कलमसः विद्याभिनय सम्पन्नी ब्राह्मणि गोविहस्तिनी शुनि चैव स्वपाके च पण्डितः समदर्शिनः इहैव त्वेर्जितः सर्गो येषां साम्ये स्थितं मनः इहैव त्वेर्जितः सर्गो येषां साम्ये स्थितं मनः निर्दोषं हि समं ब्रह्म तस्मात् ब्रह्मणि ते स्थितः न प्रहिष्यत् प्रियं प्राप्यो न दीयत् प्राप्यो च प्रियं स्थिरो बुद्धिरसंमूढो ब्रह्मणि स्थितः बाह्यस्पर्शेषु अशक्तात्मा बिन्दत्वात्मोनि यत्सुखं स ब्रह्मो योगो युक्तात्मा सुखम् अक्षयम् अश्नुते ये हि संस्पर्शजा भोगा दुःखो जन एव ते आद्यन्तवन्तः कुन्तेयो न तेषु रमते वदः शक्नोति हैवो यः सोढुं प्राको शरीरविमोक्षणात् कामक्रोधोद्भवं वेगं स युक्तः स सुखी नरः यो अन्तः सुखो अन्तरारामस्तथा अन्तर्योतिरेव यः स योगी ब्रह्म निर्वाणं ब्रह्मभूत अधिगच्छति लभन्ते ब्रह्म निर्वाणं ऋषयः क्षीणकलमसः छिन्नद्वैधा यतात्मनः सर्वभूतहिते रतः कामो क्रोधो वियुक्तानां योतीनां यतचेतसाम् अभीतो ब्रह्म निर्वाणं वर्तते विदितात्मनम् स्पर्शानो कृत्वा बहिर्वहवांश्च चक्षुश्चैवान्तरे भ्रवः प्राणाप्राणौ समो कृत्वा नाशाभ्यन्तरचारिणौ यतेन्द्रियो मनोबुद्धिर् मुनीर्मोक्षोपरायणः विगतेच्छाभयो क्रोधो यः सदा मुक्तो एव स भोक्तारं यज्ञो तपसां सर्वलोको महेश्वरं सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिं मृच्छति ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्वायं योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मो संन्यासयोगो नाम पञ्चमोऽध्यायः समाप्तः अथो श्रीमद्भगवद्गीतासु उपनिषत्सु षष्ठोऽध्यायः प्रारम्भः ध्यानो योगः श्री भगवानुवाच अनाश्रितः कर्मफलं कार्यं कर्म करोति यः स संन्यासी च योगी च न निरग्निर्न चाक्रियः यं संन्यासम् इति प्राहुर्योगं त्वं विद्धि पाण्डव न हि असंन्यास्तो संकल्पो योगी भवति कश्चन आरुरुक्षोर्मुनेर्योगं कर्म कारणमुच्यते योगारुरस्य तस्यैव समः कारणमुच्यते यदा हि नेन्द्रियार्थेषु न कर्मसु अनुसज्यते सर्वो संकल्पो संन्यासी योगारुढस्तदुच्यते उद्धरेत् आत्मनात्मनं नात्मनम् अवसादयेत् आत्मैव हि आत्मनो बन्धुरात्मैव रिपुरात्मनः बन्धुरात्मा आत्मनस्तस्य येनात्मैव आत्मनायितः अनात्मनस्तु शत्रुत्वे वर्तेत्वात्मैव शत्रुवत् जीतात्मनः प्रशान्तस्य
Paramatma samahitaha shitoshno sukha dukhesu tatha manapamanayuhu jnano vijnano tittatma kutastho vijitendriyaha yukto iti uchyate yogi samo loshtasmo kanchanaha shruhit mityariyo udasino madhyastho desho bandhushu sadhushu opi cha papishu samo buddhir visishvate yogi junjito satatam atmanam rahasi sthitaha yogi junjito satatam atmanam rahasi sthitaha ekaki yato chitvatma nirasir aparigraha suchaudese pratishthapo sthiram asanam atmanah nati Uchitvam natinicham chailajino kushatvaram tattvaikagram manah kritva yato chittendriya akriyah upo vishvasvane yunyad yogomatmo vishuddvai samam kayo shirogrivam dharayan achalam sthirah Sangprekhyo nasikagram swam disaschanavalokayan prashantvatma vigato vir brahmachari pratisthitaha manah sangyammo machitto yukto ashitamatparah Junjannevam sadatmanam yogi niyatamanasaha Shantiṃ nirvāno paramāṁ matsaṃstham adhigacchati Junjannevam sadātmānam yogi niyato mānasaha Shantiṃ nirvāno paramāṁ matsaṃstham adhigacchati Nāti asnatastu yoga asti na chaikāntam anasnataha na chati sapna silasya jagrato naiva charjuna yuktahara viharasya yukto chestasya karmasu yukto sapnava bodhasya yogo bhavati dukshaha jadabiniyatam chityam atmanevavatishtate nispriha sarvakamebhyo yukto iti uchyate tada jathadipo nibatastho ningati sopamasmrita jathadipo nibatastho ningati sopamasmrita yogino yato chittasyo junyato yogamatmanah jatropo ramati chityam nirudhyam yogosevaya Yatro chaivatmanatmanam pashyannatmani tushyati Sukham atmantikam yatyat buddhigrahyam matindriyam Vetti yatro na chaivayam sthitas chalati tattatah Yam labdha chaparam labham mannate nadhikam tatah Yasmina sthito na dukshena guru napi vichalate Tvam vidyat dukkho sangyogo viyogam yoga sangitam Sa nischayena yoktavyo yogo anirbhinna chetasa Sankalpo prabhavano kamano tvaktva sarvano aseshataha Mano saivendriya gramam Viniyam samantataha sanai shanai ruparamed buddhya dhriti grihitvaya atmo sangstam manaha kritvana kinchido pichintayet Yato yato nischarati manahas chanchalam asthiram tatahastato niyam maitad atman neva basam nait Prashanto manasam hi enam
Yoginam Sukhamattamam Upaiti Shanto Rajasam Brahmabhutam Makalmasam Prushanto Manasam Hi Enam Yoginam Sukhamottamam Upaiti Shanto Rajasam Brahmabhutam Akalmasam Junjannevam Sadatmanam Yogi Bigatakalmasaha Sukhena Brahmo Sangsparsham Attantam Sukhamashnute Sarvo Bhutastomatmanam Sarvo Bhutani Chatmani Ikshate Yoga Yuktatma Sarvatro Samadarshanah Sarvo Bhutastomatmanam Sarvo Bhutani Chatmani Ikshate Yoga Yuktatma Sarvatro Samadarshanah Yo mang pashyati sarvatro sarvam cha mai pashyati tashaham na pranashvami sa cha me na pranashvati sarva bhuta sthitam yo mam bhajati katvam asthitah sarvatha vartamana yopi sa yogi mai vartate atmopamena sarvatro Samam pashyati jorjuna sukham va jodiva duksham sa yogi paramomatah si arjunvacha jo ayam yogastvaya proktah samena madhusudana etasvaham na pashyami chanchalatvat sthitim sthiram Se Arjunvacho Jo Ayam Yogastvaya Praktah Sammena Madhusudana Etasvaham Na Pashyami Chanchalattat Sthitim Sthiram Chanchalam Hi Manaha Krishna Pramati Balavadvidam Tashyaham Nigraham Manne Vayorivo Sudhuskaram Se Bhagavanvacho Asaṃsayam mahābāho mano durnirigraham chalam abhyāsena tukanteyo vairagyena cha grihate asaṃjatātmanā yogo duspraappo iti me matihi vashvātmanā tu yatata shakyo abhāptum upāyataha Si Arjunvacha Ajatihi Shraddhayo Peto Yogat Chalita Manasaha Aprappo Yogo Sangsiddhim Kangotim Krishno Gachati Si Arjunvacha Ajatihi Shraddhayo Peto Yogat Chalita Manasaha Aprappo Yogo Sangsiddhim Kangotim Krishna Gachati Kaschitno Uhayo Bibrashtaha Chinnabhro Mivo Nashati Apratishto Mahavaho Bimudo Brahmanaha Pati Etatme Shamsayam Krishna Chetum Arhasi Ashishataha Twad Annaha Shamsayasyasyo Chetva na hi upapadvate Sri Bhagavan vacha Partho naiveha namutra Vinashahastasya vidyate Na hi kalyana krit kaschit Durgatim tato gachati Prappo punno kritam lokan ushitva Shashatihi samaha Suchinam Srimatam Gehi Yogo Vrashto Avijayate Athava Yoginam Evo Kule Bhavati Dhimatam Etadhi Durlabhataram Loki Janmo Jadidrisham Tatrotam Buddhi Sangyogam Labhati Paurbodehikam Jatati cha tato bhuyaha
संसिद्धौ कुरु नंदनो पूर्वाभ्यासेन तेनैव ह्रियते हि अवसो अपि स जिज्ञासुरोपि योगस्य शब्द ब्रह्माति वर्तते प्रयत्नात् यतो मानस्तु योगी संशुद्ध किल्विषः अनेको जन्मो संसिद्ध स्ततो याति परं गतिं तपस्विभ्यो अधिको योगी ज्ञानिभ्यो अपि मतो अधिकः कर्मिभ्योश्चाधिको योगी तस्मात् योगी भवार्जुन तपस्विभ्यो अधिको योगी ज्ञानिभ्यो अपि मतो अधिकः कर्मिभ्योश्चाधिको योगी तस्मात् योगी भवार्जुन योगीनाम् अपि सर्वेषां मद्गतेनान्तरात्मना श्रद्धावान् भजति यो मां स्वामे युक्तो तमो मतः ओम तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मो विद्वायं योगशास्त्रे श्रीकृष्णार्जुन संवादे आत्मसंयम योगो नाम षष्ठोऽध्यायः अथो श्रीमद्भगवद्गीतासु उपनिषत्सु सप्तमोऽध्यायः प्रारम्भः ज्ञानो विज्ञान योगः श्री भगवान वाच मय्याशक्तमनः पार्थो योगं जुञ्जन् मदाश्रयः असंशयं समग्रं मां यथा ज्ञास्योऽसि तच्छृणु ज्ञानं ते अहं सविज्ञानम् इदं वक्ष्यामि अशेषतः जज्ज्ञात्वा नेहो भूयो अन्नज् ज्ञातव्यम् अवशिष्यते मनुष्याणां सहस्रेषु कश्चिज्जतति सिद्धये जततामोऽपि सिद्ध्यानां कश्चित् मां वेत्ति तत्ततः भूमिराप अनलो वायुः खं मनो बुद्धिरेव च अहंकार इतियं मे भिन्ना प्रकृतिरष्टधा अपरियाम इतस्तु अन्याम प्रकृतिं विद्धि मे पराम जीवो भूतं महाबाहो जयेदं धर्जते जगत् एतज्जोनीनि भूतानि सर्वानि इति उपधारयो अहम् कृष्णस्य जगतः प्रभवः प्रलयस्तथा मत्तः परतरं न्यान्यात् किञ्चित् अस्ति धनञ्जयो मयि सर्वमिदं प्रोतं सूत्रे मणिगणा इव रसो अहम् अप्सुकन्तेयो प्रभास्मि शशिसूर्ययोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं निषु पुण्यो गन्धः पृथिव्याञ्च तेजश्चास्मि विभावसु जीवनं सर्वभूतेषु तपोश्चास्मि तपःशिषु बीजं मां सर्वभूतानां विद्धि पार्थो सनातनं बुद्धिर्बुद्धिमतामस्मि तेजो तेजसि नामहं बलं बलवतां चाहं कामो रागो विवर्जितं धर्माविरुद्धो भूतेषु कामोऽस्मि भरतर्षभ जे चैव सत्तिकाभावा राजोसहस्तमसाश्च जे मत्तो एवेति तानो विद्धि न तु अहं तेषु ते मयि त्रिभिर्गुणमयैर्भावैरेभिः सर्वमिदं जगत् महितं नाभिजानाति मामेभ्यो परमव्ययं त्रिभिर्गुणमयैर्भावैरेभिः
sarvamidam jagat mahitam nabhi janati mamebhyo paramabhayam daivihi esha gunamai mama maya durattaya mamebo je prapadante mayametam tarantite namam duskritino mudaha prapadante naradhamaha mayaya parito jnana asuram bhavamasritaha chaturvida vayante mam janaha sukritino arjuna arto jigyasur artharthi jnani cha bharatarshava tesham jnani nikto yukto eko bhaktir visishvate priyo hi jnanino iti artham aham sa cha mama priyaha udaraha sarvo evaite jnani tvatmaivo me matam asthitaha swahi yuktatma mamevanuttamam gatim bahunam janmanamante jnanovano mam prapaddati vasudevaha sarvamiti samahatta sudurlavaha kamaistvaistvair hito jnanaha prapaddante annodevataha tvam tvam niyamam asthayo prakitva niyotaha svaya yo yo yam yam tanum bhaktaha shraddhayarchitamichyati tasyo tasyachalam shraddhyam tameva vidodhami aham shataya shraddhaya yuktaha tasyaradhanam mihate labhate cha tataha kaman mayaivo bhitana hitano antobhattu phalam tesham tadbhavati alpamedasam devano devo jajo janti madbhakta janti mamapi abhyaktam vyaktim apanyam mannante mam abuddhayoho param bhavam ajananto mamabhayam manuttamam naham prakashah sarvasyo yogo maya samabhritah mulo ayam nabhi janati loko mam ajam abhayam vedaham samititani vartamanani cha arjuno bhavishyani cha bhutani mam tu vedo na kaschano icchaddesh samutthena dando moheno bharato sarva bhutani sammoham sarge yanti parantapo yesham tu antagatam papam jananam punno karmanam te dando moho nirmukta bhajante mam diravrataha jara marano mokshayo mamasritto jatanti ye te brahmo tad viduhu krishnam adhyatmam karmo chakhilam shadhi bhutadhi dvaivam mam shadhi yagyam cha je viduhu prayano kalayopi cha mam te vidur yukto chetasah shadhi bhutadhi dvaivam mam shadhi yagyam cha je viduhu prayano kalayopi cha mam te vidur yukto chetasah om tat sat iti simad bhagavad gita su upanishad su brahma vidyayam yogo shastre sikishna arjuna sangvade gyano vigyano yogo namo saptamo adhyayah samaptah atho simad bhagavad gita su upanishad su ashtamo adhyayah prarambah अक्षर ब्रह्म योगः श्री अर्जुन वाच किं तत् ब्रह्म किं आध्यात्मं किं कर्म पुरुषोत्तम
Adhibhutam chakim praktam adhidaivam kimuchyate si arjunvacha kim tat brahma kim adhyatvam kim karma purushottam adhibhutam chakim praktam adhidaivam kimuchyate adhiyagyah katham ko atro dehe asmin madhusudana prayano kale cho katham Geyo Voshi Nyatatma Bhi Se Bhagavan Vacha Aksharam Brahma Paramam Sabhavo Adhyatam Uchyate Bhuto Bhavad Bhavo Karo Visargaha Karma Sangitaha Adhibhutam Kharo Bhavaha Purushas Chadhi Daivatam Adhiyogyo Aham Mevatro Dehe deho vritambara Antakkali chamameva smaran uktva kalevaram Yah prayati samadbhavam Yati nasti atro shansayoho Jam jam baupi smaran bhavam Tejatiyante kalevaram Tvam tamevaitikanteyo Shadas tadbhava bhavitaha Tashmat sarveshu kaleshu maam manasmara juddhacha mai arpito mano buddhir maamai vashyashi asamsayam Tashmat sarveshu kaleshu maam manasmara juddhacha maya arpito mano buddhir maame vashyashi asamsayam Abhyaso yoga yuktena chetasana nugamina parampurusham divyam jati parthanu chintayan Abhyaso yoga yuktena chetasana nugamina parampurusham divyam jati parthanu chintayan Kovim puranam unushasitaram Manoraniyam samanusmarajya sarvasya dhataram machintarupam aditya varanam tamasah parastat prayana kale manasa chalena bhaktya yukto yoga balena chaivo bhruvar madhye pranam avishya sammak satam param purusham upaiti divyam jadaksharam veda vido vadanti Vishanti yad jatayu vitorayaha jadichanta brahmacharjam charanti tatte padam sangrahena pravakshe sarvodvarani sangyammo mano hridi niruddhacha murdhi adhayatmanaha pranam asthito jogodharanam omiti ekaksharam brahmo Baharan mamanasmaran ya prayati tayan deham sayati paramam gatim sarvo darani sangyamyo mano hridi niruddhacha murdhi adhayatmanaha pranam mastito yogodharanam omiti ekaksharam brahmo Baharan mam manusmaran yah prayati tayana deham sayati paramam gatim ananna chetaha satatam yo mam smarati nittasaha tasyaham sulabaha partho nitto yuktasya yoginaha mam upetto punarjanmo dukshalayam ashashatam napnubanti mahatmanaha Sangsiddhim paramam gataha Abrahma bhuvana lokaha Punaravartinaha arjuna Mamupetto tu kanteyo Punarjanma navidvati Sahasra yuga pariyantam Maharshat brahmano viduhu Ratrim yuga sahasrantam Te aho ratro vidojanaha Abhyaktat bhaktayoho sarvaha
प्रभवन्ति अहोरागमे रात्रागमे प्रलीयन्ते तत्रैवाव्याप्तो सङ्गके भूतग्रामः स एवायं भूत्वा भूत्वा प्रलीयते रात्रागमे अवशः पार्थो प्रभवति अहोरागमे परः तस्मात्तु भावो अन्यो अव्याक्तो अव्याक्तात् सनातनः यः स सर्वेषु भूतेषु नश्यत्सु न विनश्वति अव्याक्तो अक्षरो इति उक्तः स्तम् आहु परमां गतिं यं प्राप्तो न निवर्तन्ते तद्ध्यामो परमं मम अव्याक्तो अक्षरो इति उक्तः स्तमाहु परमां गतिं यं प्राप्तो न निवर्तन्ते तद्ध्यामो परमं मम पुरुषः स परः पार्थो भक्त्या लभन्ति त्वनन्नया यास्यन्तः स्थानि भूतानि जेनो सर्वमिदं ततं यत्रो काले तु अनावृत्तिम् आवृत्तिं चैव योगिनः प्रयाता यन्ति त्वं कालं वक्ष्यामि भरतर्षभ यत्रो काले तु अनावृत्तिम् आवृत्तिं चैव योगिनः प्रयाता यान्ति त्वं कालं वक्ष्यामि भरतर्षभ अग्निर्ज्योतिरः शुक्लः षण्मासा उत्तरायणं तत्रो प्रयाता गच्छन्ति ब्रह्मो ब्रह्मो विदुजनः धूमो रात्रिस्तथा कृष्णः षण्मासा दक्षिणायणं तत्रो चान्द्रोमसं योगी प्राप निवर्तते धूमो रात्रिः तथा कृष्णः षण्मासा दक्षिणायनं तत्रो चान्द्रमसं योगी प्राप्पो निवर्तते शुक्लो कृष्णे गतिः एते जगतः शाश्वते मते एकया याति अनावृत्तिम् अन्यया वर्तते पुनः शुक्लो कृष्णे गतिः एते जगतः शाश्वते मते एकया याति अनावृत्तिम् अन्यया वर्तते पुनः नैते श्रीति पार्थो जानन् योगी मह्यति कश्चन तस्मात् सर्वेषु कालेषु योगो युक्तो भवार्जुनो वेदेषु यज्ञेषु तपसु चैव दानेषु यत् पुण्यो फलं प्रदिष्टम् अप्तेति तत्सर्वमिदं विदित्वा योगी परं स्थानम् उपैति चाद्दं वेदेषु यज्ञेषु तपःषु चैव दानेषु यत् पुण्यो फलं प्रदिष्टम् अत्येति तत्सर्वमिदं विदित्वा योगी परं स्थानम् उपैति चाद्दम् ॐ तत्सत् इति श्रीमद्भगवत् गीतासु उपनिषत्सु ब्रह्मविद्वायं योगो शास्त्रे श्रीकृष्णार्जुनसंवादे अक्षरो ब्रह्मयोगो नाम अष्टमोऽध्यायः समाप्तः अथो श्रीमद्भगवद्गीतासु उपनिषत्सु नवमोऽध्यायः प्रारम्भः रायो विद्या रायो गुह्यो योगः श्रीभगवानुवाच इदं तु ते गुह्यतमं प्रवक्ष्यामि अनसूयभि ज्ञानं विज्ञानसहितं यद्ज्ञात्वा मोक्षस्य शुभाद् राजविद्वारायो गुह्यं पवित्रमिदमुत्तमं प्रत्यक्षावगमं धर्मं सुसुखं कर्तुमव्ययम्
अश्रद्धानः पुरुषा धर्मस्यास्सो परन्तप अप्राप्मां निवर्तन्ते मित्तु संसार बत्मनि मया ततमिदं सर्वं जगत् अव्यक्तमूर्तिना मत्स्थानि सर्वभूतानि न चाहं तेषु अवस्थितः न च मत्स्थानि भूतानि पश्यमे योगमैश्वरं भूतो भृत् न च भूतस्थो ममात्मा भूतभावनः यथा आकाशस्थितो नित्यं वायुः सर्वत्र गोमहानो तथा सर्वाणि भूतानि मत्स्थानि इति उपधारयो सर्वो भूतानि कन्तेयो प्रकृतिं यान्ति मामिकं कल्पोक्षये पुनस्तानि कल्पाद्दौ विसृज्यामि अहं प्रकृतिं स्वाम् अवष्टभ्यो विसृज्यामि पुनः पुनः भूतोग्राममिमं कृष्णम् अवसं प्रकृतेर्वशात् न च मम तानि कर्माणि निवर्णन्ति धनञ्जयो उदासीनवदासीनम् असक्त्यं तेषु कर्मसु मयाधक्षेण प्रकृतिः स्वीयते सचराचरं हेतूनानेन कन्तेयो जगद्विपरिवर्तते अवजानन्ति मां मूढा मनुषीं तनुमाश्रितं परं भावमजानन्तो मम भूतमहेश्वरं मोघाशामोघकर्मानो मोघोज्ञानविचेतसः राक्षसीम् असुरीं चैव प्रकृतिं महिनीं श्रुतः महात्मनास्तु मां पार्थो दैवीं प्रकृतिमाश्रितः भजन्ति अनन्यो मनसो ज्ञात्वा भूतादिमव्ययं सततं कीर्तयन्तु मां यतन्तश्च धीरव्रतः नमस्वन्तश्च मां भक्त्या नित्ययुक्ता युपासते ज्ञानो योग्येन चापि अन्ये जजन्तु माम् उपासति एकत्वेन पृथकत्वेन बहुधा विश्वतो मुखम् अहं क्रतुरहं यज्ञः स्वाधा अहम् अहमौषधं मन्त्रो अहम् अहमेवाज्यम् अहम् अग्निम् अहम् हुतं पिताहमस्यो जगत् माता धाता पितामहः वेद्यं पवित्रमंकारो रिको सामो जजुरेव च गतिर्भर्ता प्रभुः साक्षी निवासः शरणं सुहृत् प्रभवः प्रलयः स्थानं निधानं बीजमव्ययं तपामि अहम् अहं वर्षं निगृह्णामि उत्सृज्यामि च अमृतं चैव मृत्युश्च सदसच्चाहम् अर्जुन त्रैविद्वा मां सोमोपहापूतपापा यज्ञैरिष्ट्वा स्वर्गतिं प्रार्थयन्ते ते पुण्यमास्वाद्यो सुरेन्द्रलोकं वस्नन्ति दिव्यानो दिवि देवभोगानो ते त्वं भूत्वा सर्गो लोकं विशालम् क्षिणे पुण्ये मत्तलोकं विशन्ति एवं त्रयीधर्मम् अनुप्रपन्या गतागतं कामो कामा लभन्ते अनन्यश्चिन्तयन्तो मां ये जनः पर्युपासति तेषां नित्ताभियुक्तानां योगक्षेमं वहाम्यहम् जेयोपि अन्नदेवता भक्त्या जजन्ते श्रद्धयान्वितः तेयोपि मामेव कुन्तेयो जजन्ति अविधिपूर्वकम् अहं हि सर्वयज्ञानां भक्त्या च प्रभुरेव च न तु माम् अभिजानन्ति तत्तेनातश्चवन्ति ते यान्ति देवव्रता देवानो पितृण यान्ति पितृव्रतः भूतानि यान्ति भूतेज्या
यान्ति मद्याजिनो ओपीमाम पत्रं पुष्पं फलं तोयम् जो मे भक्त्या प्रजच्छति तदहं भक्ति उपहृतम् अश्नामि प्रजतात्मनः यत् करोषि यद् अश्नासि यद् युहोषि ददासि यत् यत् तपस्सि कुन्तेयो तत् कुरुष्व मदर्पणम् शुभाशुभो फलैरेवं मोक्षसे कर्मबन्धनैः संन्यासयोगयुक्तात्मा विमुक्तो माम् उपैश्वसि समो अहम् सर्वभूतेषु न मे देशोऽस्ति न प्रियः ये भजन्ति तु मां भक्त्या मयि ते तेषु चापि अहम् अपि चेत् सुदुराचारो भजति माम् अनन्यभाग् सदुरेव समन्तव्यः सम्यक् व्यवोषित हि स्वः क्षिप्रं भवति धर्मात्मा सच्छान्तिं निगच्छति कुन्तेयो प्रतिजानीहि न मे भक्तः प्रणश्यति मां हि पार्थो व्यपाश्रितो येयोऽपीषु पापो जोनयोः स्त्रियो वैश्यः तथा शूद्रः स्तेयोऽपि यान्ति परां गतिं किं पुनर्ब्रह्मणा पुण्या भक्त्या राजर्षयोस्तथा अनित्यम् असुखं लोकम् इमां प्राप्यो भजस्व मां मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु ममे वैश्यसि युक्तैवम् आत्मनं मत्परायणः ओम तत्सत् इति भगवद् गीतासु उपनिषत्सु ब्रह्म विद्वायम् योगो शास्त्री श्री कृष्णार्जुन संवादे राजो विद्यारायो गुह्य योगो नाम नवमोऽध्यायः समाप्तः अथो श्रीमद् भगवद् गीतासु उपनिषत्सु दशमोऽध्यायः प्रारम्भः श्री विभूतियोगः श्री भगवान् वाच भूयो एव महाबाहो शृणु मे परमं वचः यत्ते अहं प्रियमानाय वक्ष्यामि हितकामया न मे विदुः सुरगणः प्रभवं न महर्षयोः अहम् आदिर्हि देवानां महर्षीनाञ्च सर्वशः जो माम् अजम् अनादिञ्च वेत्ति लोकमहेश्वरम् असङ्मूढः समर्तेषु सर्वपापैः प्रमुच्यते जो माम् अजम् अनादिञ्च वेत्ति लोकमहेश्वरम् असङ्मूढः समर्तेषु सर्वपापैः प्रमुच्यते बुद्धिर्ज्ञानम् असङ्मोः क्षमा सत्यं दमः समः सुखं दुःखं भवो अभावो भयं च अभयमेव च अहिंसा समता तुष्टिः तपो दानं जसो अजसः भवन्ति भावा भूतानां मत्तो एव पृथक् वेदः महर्षयोः सप्तो पूर्वे चत्वारो मनवहस्तथा मद्भावा मानसा याता येषां लोक इमः प्रियः एतां विभूतिं योगञ्च ममो यो वेत्ति तत्ततः स अविकम्पेन योगेन युज्यते नात्र संशयोः अहं सर्वस्व प्रभवो मत्तः सर्वं प्रवर्तते इति मत्वा भजन्ते मां बुधाभावसमन्वितः मच्चित्ता मद्गतप्राणा बोधयन्तः परस्परं कथयन्तश्च मां नित्यं तुष्यन्ति च रमन्ति च तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगं त्वं येन माम् उपयान्ति ते
तेषामेवानुकम्पार्थम् अहम् अज्ञानजं तमः नाशयामि आत्मोभावस्थो ज्ञानदीपेन भाष्यता। से अर्जुन वाच परम ब्रह्म परमं धामो पवित्रं परमं भवानो पुरुषं शाश्वतं दिव्यं आदि देवं अजं विभुम् आहुस्तं ऋषयोः सर्वे देवर्षीर नारदस्तथा अशीतो देवलो व्यासः स्वयं चैव बभृषि मे सर्वं एतत् ऋतं मन्ये जन्मं वदसि केशव न हि ते भगवन् व्याक्तिं विदुर्देवा न दानवः सर्वं एतत् ऋतं मन्ये जन्मं वदसि केशव न हि ते भगवन् व्याक्तिं विदुर्देवा न दानवः स्वयं मेवात्मनात्मनं वेत्थो त्वं पुरुषोत्तमो भूतो भावन भूतेश देवदेवो जगत्पते वक्तुम् अर्हसि अशेषेण दिव्या हि आत्मो विभूतयोः जाभिर् विभूतिभिर् लोकान् इमांस्तं व्यपोत्तिष्ठसि कथं विद्याम् अहं योगिं स्तं सदा परिचिन्तयन् केषु केषु च भावेषु चिन्तो ओषि भगवन् मया विस्तरेणात्मनो योगं विभूतिञ्च जनार्दनो भूयोः कथयो तृप्तिर्हि शृण्वतु नास्ति मे अमृतम्। श्री भगवान् वाच हन्तो ते कथयिष्यामि दिव्या हि आत्मो विभूतयोः प्रधान्यतः कुरुश्रेष्ठो नास्ति अन्तो विस्तारस्य मे अहमात्मा गुराकेशो सर्वभूताशयस्थितः अहमात्मा गुराकेशो सर्वभूताशयस्थितः अहम् आदिश्च मध्यञ्च भूतानाम् अन्त एव च आदित्यानाम् अहम् विष्णुर्ज्योतिषां रविरंशमानो मरीचिर्मरुतामस्मि नक्षत्राणाम् अहम् शशि वेदानाम् सामवेदोऽस्मि देवानाम् अस्मि वासवः इन्द्रियाणाम् मनश्चास्मि भूतानाम् अस्मि चेतना रुद्राणां शङ्करश्चास्मि वित्तेशो यक्षरक्षसं वशूनां पावकश्चास्मि मेरुः शिखोरीणामहं पुरोधः शाञ्च मोक्षं मां विद्धि पार्थ बृहस्पतिं सेनानीनामहं स्कन्दः सरसाम् अस्मि सागरः महर्षीणां भृगुरहं गीरामस्मि मेक अक्षरं यज्ञानं जपो यज्ञोऽस्मि स्थावराणां हिमालयः असत्तः सर्ववृक्षाणां देवर्षीणां च नारदः गन्धर्वाणां चित्ररथः सिद्ध्यानां कपिलो मुनिः उच्चैश्रवसमस्यानां विद्धि माम् अमृतोद्भवम् ऐरावतं गजेन्द्राणां नराणां च नराधिपम् आयुधानाम् अहं वज्रं धेनूनाम् अस्मि कामधुक् प्रयोजनाश्चास्मि कन्दर्पः सर्पाणाम् अस्मि वासुकिः अनन्तश्चास्मि नागानां वरुणो जादसामहं पितॄणाम् अर्यमा चास्मि यमः संयमतामहं प्रह्लादश्चास्मि दैत्यानां कालः कलयतामहं
mriganancho mrigando aham vaineti yascho pakshinam pavanah pravatamasmi ramah sastro vritamaham jhasanam makarasyasmi srotosam upiyannavi sarganam adirantascho madhanchaivaham arjuno adhatto vidva vidyanam badah pravadatamaham aksharanam akarosmi dandah samasikasacha aham eva akshayam kalo dhata aham vishyato mukhah mrityuh sarvo harascham mudbhavascha bhavishyatam mrityuh sarva harascham mudbhavascha bhavishyatam kirtihi srid bako cha narinam sritir medha dhritihi kshama brihatsamo tatha shamnam gayatri chandasamaham masanam margosisso aham ritunam kusumakaraha dutam chalayatamasmi teyah teyasvi namaham jayovasmi vyavasayosmi satyam satyabhatamaham vrishinam vasudeva asmi pandavanam dhananjayoho muninam opi aham vyasaha kavinam ushanakavihi dando damayatamasmi nitirasmi jigishatam maunam chaivasmi guhyanam jnanam jnano vatamaham jachapi sarvabhutanam bijam tad aham arjuna na tadasti vinayat shat maya bhutam characharam nanto asti mamo divyanam vibhuti nam parantapa esho tat uddeshatah prakto vibhuter vistaro maya yajyat vibhuti mat satyam srimat uryitam eva va tat tat eva avagaccho tvam mamote yo amsa sambhavam yad yad vibhuti mat satyam srimat uryitameva va tat tat devav gachho tvam mamo teyo amsa sambhavam athava bahunaitena kingatena tavarjuna vistabhyaham idam krishnam ekansena sthito yagat om tat sat iti Srimad Bhagavad Gitasu Upanishatsu Brahmo Vidvayam Yoga Sastre Sri Krishna Arjuna Sangvade Vibhuti Yoga Namo Dasamodhyayoh Samaptah Atho Srimad Bhagavad Gitasu Upanishatsu Ekadaso Dhyayah Prarambah Vishwa Rupa Darshana Yogah Sri Arjuna Vacha Madano Gruhaya Paramam Guhyam Adhyatva Sangitam Yatta Yuktam Vachastena Mohuvayam Bhigato Mamo Bhavappayo Hi Bhutanam Sruto Vistaraso Maya Tattaha Kamala Patraksho Mahatyam upi chabhayam evam etat jatattho tam atmanam parameshvara drashtumichhamite rupam vaishvaram purushottama mannase yadi tachakyam maya drashtum iti prabhu yogeshvaro tato me tvam darshayatmanam abhayam Sri Bhagavan vacho pashyome partho rupani satosu atho sahasrasah
नानाविधानि दिव्यानि नानावर्णाकृतीनि च पश्यादित्तानो वसूनो रुद्रानोऽसीनौ मरुतस्तथा बहूनि अदृष्टपूर्वाणि पश्याश्चर्याणि भारत इहैकस्तं जगत् कृष्णं पश्याद्दो सचराचरं ममो देहे गुराकेश जच्चान्न द्रष्टुमिच्छसि न तु मं शक्षसि द्रष्टुम् अनेनैव सचक्षुषा दिव्यं ददामि ते चक्षुः पश्यामि योगमैश्वरम् संजय उवाच एवम् उक्त्वा ततो राजन् महायोगेश्वरो हरिः दर्शयामास पार्थायो परमं रूपमैश्वरम् अनेकवक्तोनयनम् अनेकाद्भुतदर्शनम् अनेकदिव्याभरणम् दिव्यानेकोद्धतायुधम् दिव्यो माल्यांबरोद्धरम् दिव्यो गंधानुलेपनम् सर्वाश्चर्यमयम् देवम् अनन्तं विश्वतो मुखम् दिवि सूर्य सहस्रस्य भवेद् युगपत् उत्थिता यदि वा सदृशी सा साद्भासहस्तस्य महात्मनः तत्रैकस्थो जगत्कृष्णं प्रविभक्तो मनेकोधा अपश्यद्देवदेवस्य शरीरे पाण्डवहस्तदा ततो स विस्मयाविष्टो हृष्टो रोमा धनञ्जयः प्रणम्य शिरसा देवं कृताञ्जलिरभाषतो श्री अर्जुन वाच पश्यामि देवास्तव देव देहे सर्वांस्तथा भूत विशेष संघान् ब्रह्मानमीशं कमलासनस्तं ऋषिंश्च सर्वानुरागांश्च दिव्यान् अनेकबाहूरुदरवक्तनेत्रं पश्यामि तं सर्वतो अनन्तरूपं नान्तं न मध्यं न पुनस्तवादिं पश्यामि विशेषरवीशरूप किरीटिनं गदिनं चक्रिणं च तेजोरसिं सर्वतो दीप्तमन्तं पश्यामि त्वं दुर्निरीक्षं समन्ताद् दीप्तानलार्कोद्युतिमप्रमेयं तमाक्षरं परमं वेदितव्यं तमस्य विश्वस्य परं निदानं तमाव्ययो शाश्वतो धर्मगुप्ता सनातनस्त्वं पुरुषो मतो मे अनादिमाद्यान्तमनन्तवीर्यम् अनन्तबाहुं शशिसूर्यनेत्रम् पश्यामि त्वं दीप्तो हुताशवक्तं सतेजसा विश्वमिदं तपन्तं दाव्या पृथिव्योरिदमन्तरं हि व्याप्तं तजैकेन दिशश्च सर्वः दृष्ट्वाद्भूतं रूपमुग्रं तवेदम् लोकोत्रयं प्रोवथितं महात्मन् ओमी त्वां सुरसंघा विशन्ति केचिद्भीता प्राञ्जलयोः गृह्णन्ति अस्तीति उक्त्वा महर्षि सिद्धसंघः
स्तुन्वन्ति त्वां स्तुतिभिः पुष्कलादिभिः रुद्रादित्ता वसवो ये च साध्या विशेयसिनौ मरुतश्चोष्मपाश्च गन्धर्वयक्षा सुरसिद्धसङ्गा वीक्षन्ते त्वं विस्मिताश्चैव सर्वे रूपं महत्ते बहुवक्तृणेत्वं महाबाहो बहु बहुरूपादं बहुदरं बहुदंष्ट्राकरालं दृष्ट्वा लोकाः प्रवोथितास्तथाहं नवः स्पृशं दीप्तमनेकवर्णं व्यत्याननं दीप्तविशालनेत्रं दृष्ट्वा हि त्वं प्रवथितान्तरात्मा धृतिं न विन्दामि समञ्च विष्णो दंष्ट्राकरालानि च ते मुखानि दृष्ट्वैव काला नलसन्निभानि दिशो न जाने न लभे च शर्मो प्रसीद देवेश जगन्निवास ओमी च त्वं धृतराष्ट्रपुत्रः सर्वे सहैवावनिपालसङ्घै भीष्मो द्रोणः सुतपुत्रोस्तथासौ सहास्मदीयै रपिजोधमुक्षै वक्त्राणि ते तरमनाविशन्ति दंष्ट्राकरालानि भयानकानि केचिद् विलग्ना दशनान्तरेषु सन्दृश्यन्ते चूर्णितैरुत्तमाङ्गै यथा नदीनां बहवोऽम्बुवेगः समुद्रमेवाभिमुखा द्रवन्ति तथा तवामी नरलोकवीरा विशन्ति वक्त्राणि अभिविज्जलन्ति यथा प्रदीप्तं जलनं प्रतङ्गा विशन्ति नासायु समृद्धवेगः तथैव नासायो विशन्ति लोकः स्तवापि वक्त्राणि समृद्धवेगः लेलीह्यसे ग्रसमानः समन्ताद् लोकान् समग्रान् वदनैर्जलद्भि तेयोभिरापूर्य जगत्समग्रं भासन्तवोग्रहा प्रतपन्ति विष्णो आक्षाहि मे को भवानुग्ररूपो नमोऽस्तु ते देववरो प्रसीदो विज्ञातुमिच्छामि भवन्तमाद्यं न हि प्रजानामि तव प्रवृत्तिं श्रीभगवान् वाचो कालोऽस्मि लोको क्षयकेत् प्रविद्धो लोकान् समार्हतुमिह प्रवृत्तः रीतेऽपि त्वं न भविष्यन्ति सर्वे ज्य अवस्थितः प्रत्यनिकेषु जोधः शिवभगवान् वाचो कालोऽस्मि लोको क्षयकृत् प्रवृद्धो लोकान् समार्हतु मिह प्रवृत्तः रीतेऽपि त्वं न भविष्यन्ति सर्वे ज्य अवस्थितः प्रत्यनिकेषु जोधः तस्मात् त्वम् उत्तिष्ठो जसो लभस्यो जित्वा शत्रूणभुङ्क्षो राज्यं समृद्धं
मयै वैते निहतः पूर्वमेव निमित्तमात्रं भव सोऽवसाचीन् द्रोणं च भीष्मं च जयोद्रथं च कर्णं तथान्यान् अपि योद्धवीरान् मया हतां स्त्वं जहिमां वथिष्ठा युद्धोऽस्य जेता शिरने शपत्नान् संजय वाचो एतत् श्रुत्वा वचनं केशवस्य कृताञ्जलिर्वेपमानः किरीटि नमस्कृत्वा भूयो एवाहो कृष्णं सगदगदं भीतभीतः प्रणम्य श्री अर्जुन वाच स्थाने ऋषिकेशो तवो प्रकृता जगत् प्रहस्यत्तनुरज्जते च रक्षांसि भीतानि दिशो द्रवन्ति सर्वे नमस्वन्ति च सिद्ध संगा कस्माच्चते न नमेरन् महात्मन् गरीयसे ब्रह्मणो ओपियादिकर्ते अनन्तदेवेशो जगन्निवासो त्वमाक्षरं सदसत् तत्परं यत् तमादिदेवः पुरुषः पुराणः तमस्य विश्वस्य परं निदानम् वेत्त्वा शिवेद्यं च परं च धाम तया ततं विश्वमनन्तरूपो वायुर्यमोऽग्निर्वरुणो शशाङ्को प्रजापतिस्त्वं प्रपितामहश्च नमो नमस्तेऽस्तु सहस्रकृत्वा पुनश्च भूयोऽपि नमो नमस्ते नमः पुरस्ताद् अथ पृष्ठतस्ते नमस्तु ते सर्वतो एव सर्वो अनन्तवीर्यामितो विक्रमस्त्वं सर्वं समाप्नोऽसि ततोऽसि सर्वः सखेति मत्या प्रसवं यदुक्तम् हे कृष्ण हे जादव हे सखेति अजानता महिमानं तवेदं मया प्रमादाद् प्रणयेन वापि जच्चावहासार्थम् असत् कृतयोऽसि विहारसज्जासनभोजनेषु एको अथो वाप्यच्युतो तत्समक्षं तत्क्षामये त्वम् अहम् अप्रमेयं पीतासि लोकोऽस्य चराचरस्य त्वमस्य पूज्यश्च गुरुर्गरीयान् न त्वत्समोऽस्ति अभ्याधिकः कुतो अन्यो लोकोस्त्रयेऽपि अप्रतिमो प्रभाव तस्मात् प्रणम्य प्रणिधाय कायं प्रसादये त्वम् अहमेशमीडं पीतेव पुत्रस्य सखेव सख्युः प्रियः प्रियायार्हसि देवो सोढुम् अदृष्टपूर्वं ऋषितोऽस्मि दृष्ट्वा भयेन च प्रव्यथितं मनो मे तदेव मे दर्शयो देवरूपं प्रसीद देवेश जगन्निवास किरीटिनं गदिनं चक्रहस्त मिच्छामि त्वं द्रष्टुमहं तथैव तेनैव रूपेण चतुर्भुजेन सहस्रबाहो भवविश्वमूर्ते श्री भगवान् वाच
श्री भगवान वाचो मया प्रसन्नेनो तवार्जुनेदं रूपं परं दर्शितं आत्मयोगात् तेयोमयं विश्वमनंतमाद्यं यन्मे तद अन्नेन न दृष्टपूर्वं न वेदो यज्ञाध्ययनैर्न दानैर्न च क्रियाभिर्न तपोभिरुग्रै एवं रूपः शक्यो अहं लोके द्रष्टुं तद अन्नेन कुरु प्रवीर माते व्यथामा च विमूढभावो दृष्ट्वा रूपं घोरम इद्रेग ममेदं व्याप्येतभि प्रीतो मनः पुनस्त्वं तदेव मे रूपमिदं प्रपश्यो संजयवाच इत्वार्जुनं वसुदेवः स्ततोक्ता स्वकं रूपं दर्शयमासो भूयः आशासयामासो च भीतमेनं भूत्वा पुनः सौम्यो वपुर्महात्मा से अर्जुन वाच दृष्टेदं मनुषं रूपं तव सौम्यं जनार्दन इदानीम् अस्मि संवृत्तः सचेतः प्रकृतिं गतः श्री भगवान वाच सुदुर्दर्शनमिदं रूपं दृष्टवानोऽसि जन्म देवायोऽपि अस्वरूपस्य नित्यं दर्शनकाङ्क्षिणः नाहं वेदैर्न तपसा न दानेन च चेज्जया शक्यो एवं विधो द्रष्टुं दृष्टवानोऽसि मां यथा भक्ता तु अनन्या शक्यो अहम् एवं विधो अर्जुन ज्ञातुं द्रष्टुञ्च तत्तेन प्रवेष्टुञ्च परन्तपो मत्कर्म कृत् मत्परमो मद्भक्तो संगवर्जितः निर्वैरः सर्वभूतेषु यः स मामेति पाण्डव ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे विश्वरूपदर्शनो योगो नामो एकादशोऽध्यायः समाप्तः अथो श्रीमद्भगवद्गीतासु उपनिषत्सु द्वादशोऽध्यायः प्रारम्भः भक्तियोगो श्रीअर्जुनवाच एवं सततो युक्ता ये भक्त्यास्त्वं पर्युपासते ये चापि अक्षरमव्याप्तं तेषां के योगवित्तमः श्री भगवान् वाच मय्याविश्वो मनो ये मां नित्ययुक्ता युपासते श्रद्धया परयोपेतहस्ते मे युक्तो तमामतः ये तु अक्षरं मनिर्देश्यम् अव्याक्तं पर्युपासते सर्वत्र गमचिन्तं च कुटस्थम् अचलं ध्रुवं संनियमेन्द्रियग्रामं सर्वत्र समबोद्धयोः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रतः क्लेशो अधिकोत्तरहस्तेषाम् अव्याक्त्यासक्तचेतसाम् अव्यक्ता ही गतिर्दुःखं देहो बद्भिरवाप्पते जेतु सर्वाणि कर्माणि मयि संन्यस्यो मत्परः अनन्येनैव योगेन मां धयन्तो युपासते त
तेषामहं समुद्धर्त्वा मृत्यु संसार सागरात् भवामि नाचिरात् पार्थो मय्यावेशित चेतसाम् मयि एव मनो आद्धत्स मयि बुद्धिं निवेशयो निवशिष्यसि मयि एव अतो ऊर्ध्वं न संशयोः अथो चित्त्यं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासो योगेन ततो मामिच्छाप्तुं धनंजयो अभ्यासे अपि असमर्थयसि मत्कर्मो परमो भवो मदर्थम ओपि कर्माणि कुर्वं सिद्धिम अवाप्सि अथैतद् ओपि अशक्तयोसि अथैतद् ओपि अशक्तयोसि कर्तुं मद्योगमाश्रितः सर्वो कर्म फलत्यागम ततो कुरु जतात्मवान् श्रेयो हि ज्ञानम अभ्यासाज ज्ञानात् ध्यानं विशिष्यते ध्यानात् कर्म फलत्यागः त्यागच्छन्तिरनन्तरम् अद्देष्टा सर्वभूतानां मैत्रियः करुणो एव च निर्ममो निरहंकारः समो दुःखो सुखः क्षमी संतुष्टः सततं योगी यतात्मा धीरनिश्चयः मर्यापितमनो बुद्धिर् जो मद्भक्तो समे प्रियः यस्मात् न उद्दीयते लोको लोकात् न उद्दीयते च यः हर्षामर्षभयोद्वेगैर् मुक्तो यः स च मे प्रियः अनपेक्षकः सुचिरदक्षो उदासीनगतव्यतः सर्वारम्भपरित्यागी जो मद्भक्तो स मे प्रियः जो न हृष्यति न दृष्टि न सचति न कंखति शुभाशुभ परित्यागी भक्तिमान यः स मे प्रियः समः शत्रौ च मित्रे च तथा मान अपमानयो शीतोष्ण सुखो दुःखेषु समः संग विवर्जितः समः शत्रौ च मित्रे च तथा मान अपमानयोः शीतोष्ण सुखो दुःखेषु समः संग विवर्जितः तुल्यो निन्दः स्तुतिर्मौनी संतुष्ट येन केनचित् अनिकेतः स्थिरमतिर् भक्तिमान् मे प्रियो नरः जेतु धर्मामृतमिदं यथोक्तं पर्युपासति जेतु धर्मामृतमिदं यथोक्तं पर्युपासति शुद्धोधानामत् परमा भक्तहस्ते अतीव मे प्रियः ओम तत्सत् इति श्रीमद्भगवद् गीतासु उपनिषत्सु ब्रह्म विद्यायां योगो शास्त्रे श्रीकृष्णार्जुन संवादे भक्ति योग नामो द्वादशोऽध्यायः समाप्तः अथो श्रीमद्भगवद् गीतासु उपनिषत्सु त्रयोदशोऽध्यायः प्रारंभः क्षेत्रो क्षेत्रज्ञो विभागयोगः श्री भगवानुवाच इदं शरीरं कन्तेयो क्षेत्रम् इति अविदीयते एतद्य वेत्ति त्वं प्राहु क्षेत्रज्ञ इति तद्विदः क्षेत्रज्ञं चापि मां विद्धि सर्वक्षेत्रेषु भारत क्षेत्रो क्षेत्रज्ञयोर्ज्ञानम् जत्तज् ज्ञानं मतं मम तत्क्षेत्रं जच्च जद्रिक् च जद्विकारी जतश्च जत् स च जो जत्प्रभावश्चो तत्समासेन मे शृणु ऋषिभिर्बहुधा गीतं छन्दोभिर्विविधै पृथक् ब्रह्मसूत्रोपदैश्चैव हेतुमद्भिर्विनिश्चितै महाभूतानि अहंकारो बुद्धिरव्याक्तमेव च
इंद्रियाणि दशैकञ्च पञ्चोच्चेन्द्रियो गोचरः इच्छाद्देशः सुखं दुःखं संघातश्चेतना धृतिः एतत्क्षेत्रं समासेन सविकारम् उदाहृतम् अमानित्यम् अदम्भित्वम् अहिंसा क्षान्तिराजवम् आचार्योपासनं शौचं स्तज्यमात्मविनिग्रह इन्द्रियार्थेषु वैराग्यम् अनहंकार एव च जन्म मृत्यु जरा व्याधि दुःखो दोषानुदर्शनम् अशक्तिरनभिषङ्गः पुत्रोदारो गृहादिषु नित्यञ्च समोचित्तत्वम् इष्टानिष्टोपोपत्तिषु मयि चानन्नयोगेन भक्तिरव्याभिचारिणी विविक्तो देशो सेवित्यम् अरतिर्जनो संसदि आध्यात्तो ज्ञाननित्वत्वम् तत्त्वज्ञानार्थदर्शनम् एतज्ज्ञानम् इति प्रोक्तम् अज्ञानम् जदतो अन्यथा गेयम् यत्तत् प्रवक्ष्यामि यद्ज्ञात्वामृतमश्नुते अनादिमत् परम् ब्रह्म न सत् तत् न सत् उच्यते सर्वतः पाणिपादं तत्सर्वतो क्षीरमुखं सर्वतः श्रुतिमल्लोके सर्वम् अवृत्ततिष्ठति सर्वेन्द्रियो गुणाभासं सर्वेन्द्रियो विवर्जितम् अशक्तं सर्वभृच्चैव निर्गुणं गुणोभोक्तृ च बहिरन्तश्च भूतानाम् अचरं चरमेव च सूक्ष्मत्वात् तद् अविज्ञेयं दूरस्त्वं चान्तिके च तत् अविभक्तं च भूतेषु विभक्तमिव च स्थितं भूतो भर्ति च तज्ज्ञेयं ग्रोसिष्णु प्रभविष्णु च अविभक्तं च भूतेषु विभक्तमिव च स्थितं भूतो भर्ति च तज्ज्ञेयं ग्रोसिष्णु प्रभविष्णु च ज्योतिषाम् ओपि तज्जतिः तमसः परमुच्यते ज्ञानं गेयं ज्ञानगम्यं हृदि सर्वस्वोऽभिष्ठितम् इति क्षेत्रं तथा ज्ञानं गेयं चोक्तं समासतः मद्भक्तो एतद्विज्ञाय मद्भावायोपपद्यते प्रकृतिं पुरुषं चैव विद्धि अनादि उभौरपि विकारांश्च गुणांश्चैव विद्धि प्रकृतिसंभवान् कार्योकर्णकर्तृत्वे हेतुः प्रकृतिरुच्यते पुरुषः सुखदुःखानां भक्तित्वे हेतुरुच्यते पुरुषः प्रकृतिस्थो हि भुङ्क्ते प्रकृतिजानुगुणान् कारणं गुणसङ्ग अस्य सदसज्जोनिजन्मसु पुरुषः प्रकृतिस्थो हि भुङ्क्ते प्रकृतिजानुगुणान् कारणं गुणसङ्ग अस्य सदसज्जोनिजन्मसु उपोद्रष्टानुमन्ता च भर्ता भोक्ता महेश्वरः परमात्मेति चापि उक्तो देहेयोऽस्मिन् पुरुषः परः ज एवं वेत्ति पुरुषं प्रकृतिं च गुणैशः य एवं वेत्ति पुरुषं प्रकृतिं च गुणैशः सर्वथा वर्तमानोऽपि न स भूयो अभिजायते
धनेनात्मनि पश्यन्ति केचिद् आत्मानमात्मना अन्ये सांख्येन योगेन कर्मयोगेन चापरे अन्ये तु एवम् अजानन्तः श्रुत्यान्येभ्यो उपासते अन्ये तु एवम् अजानन्तः श्रुत्यान्येभ्यो उपासते तेयोपि चाति तरन्ति एव मृत्युं श्रुति परायणः अन्ये तु एवम् अजानन्तः श्रुत्यान्येभ्यो उपासते तेयोपि चाति तरन्ति एव मृत्युं श्रुति परायणः यावत् संजायते किञ्चित् सत्यं स्थावर जंगमं क्षेत्रो क्षेत्रज्ञो संयोगात् तद्विद्धि भरतर्षव यावत् संजायते किञ्चित् सत्यं स्थावर जंगमं क्षेत्रो क्षेत्रज्ञो संयोगात् तद्विद्धि भरतर्षव समं पश्यन् हि सर्वत्र समवस्थितमीश्वरं न हीनः स्वात्मान आत्मनं ततो याति परां गतिं प्रकृत्वैव च कर्माणि क्रियमाणानि सर्वशः यः पश्यति तथात्मानं अकर्तारं स पश्यति यदा भूतो पृथक् भाव मेकस्तम अनुपश्यति ततो एव च विस्तारं ब्रह्म संपद्यते तदा यदा भूत पृथक् भावं एकस्तम अनुपश्यति ततो एव च विस्तारं ब्रह्म संपद्यते तदा अनादित्वात् निर्गुणत्वात् परमात्मायम् अव्ययः शरीरस्तयोऽपि कौन्तेयो न करोति न लिप्पति यथा सर्वगतं सूक्ष्मात् आकाशं नोपलिप्पते सर्वत्रावस्थितो देहे तथात्मा नोपलिप्पते यथा प्रकाशयत्ते कः कृष्णं लोकमिमं रविः क्षेत्रं क्षेत्री तथा कृष्णं प्रकाशयति भारत यथा प्रकाशयति एकः कृष्णं लोकमिमं रविः क्षेत्रं क्षेत्री तथा कृष्णं प्रकाशयति भारत क्षेत्रो क्षेत्रज्ञयोरेवम् अन्तरं ज्ञानचक्षुषा क्षेत्रो क्षेत्रज्ञयोरेवम् अन्तरं ज्ञानचक्षुषा भूत प्रकृतिं मोक्षञ्च जे विदुर्जान्ति ते परम् ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे क्षेत्रो क्षेत्रज्ञो विभागयोगो नाम त्रयोदशोऽध्यायः समाप्तः अथो श्रीमद्भगवद्गीतासु उपनिषत्सु चतुर्दशोऽध्यायः प्रारम्भः गुणत्रयो विभागयोगः श्रीभगवान् उवाच परं भूयः प्रवक्ष्यामि ज्ञानानं ज्ञानमुत्तमं यज्ज्ञात्वा मुनयोः सर्वे परं सिद्धिम् इतो गतः इदं ज्ञानम् उपाश्रित्य ममो साद्धर्मम् आगतः सर्गेयोऽपि नोपजायन्ते प्रलयेन व्यथन्ति च ममो जनिर्महद्ब्रह्म तस्मिन् गर्भं दधाम्यहं संभवः सर्वभूतानां ततो भवति भारत सर्वो जनिषु कौन्तेयो मूर्तयोः संभवन्ति यः सर्वो जनिषु कौन्तेयो मूर्तयोः संभवन्ति यः तासां ब्रह्म महद्योनिरहं बीजप्रदः पिता सत्यं रजःस्तम इति गुणः प्रकृतिसंभवः निबध्नन्ति महाबाहो
Dehe dehinam abhayam tatro satyam nirmalatya prakashakam anamayam sukho sangheno vadanati gyano sangheno chanaga rajo ragatmakam vidhi trishna sango samudbhavam tan nibodnati kanteyo karma sangheno dehinam tamahastu ajnana jambiddhi mohanam sarvadehinam pramadalasyo nidravi tan nibodnati bharata satyam sukhe sanjayati rajah karmani bharata jnanam abritto tu tamaha pramade sanjayati uto rajah tamahaschabhi bhuya satyam bhavati bharata rajah satyam tamaschaivo tamah satyam rajahastatha sarvodvareshu dehe yasmin prakaso upajayati jnanam jadatada vidyat vibridham satyam iti uto sarvodareshu dehe yasmin prakaso upajayati jnanam jadatada vidyat vibridham satyam iti uto lobah prabrittirarambah karmonam asamah spriha rajasetani jayante vibriddhe bharatarshava aprokasho aprabrittischa pramado moho evacha tamasetani jayante vibriddhe kurunandano jada satye prabriddhe tu pralayam jati dehavrit tadottamo vidam lokano amalano pratipraddate rajasi pralayam gatva karma sangi sujayate tatha pralina hastamasi muro juni sujayate karmanah sukrita swahu shaptikam nirmalam phalam rajasastu phalam dukkham ajnanam tamasah phalam satyat sanjayate jnanam rajaso lobho evacha pramado moho tamaso bhavato ajnanam evacha urdham gacchanti sattastha madhye tishtanti rajasah jaghanya guno vrittistha adho gacchanti tamasah nanyam gunebhyo kartaram jada drashtanu pashvati gunebhyascho param vetti madbhavam so adigacchati gunano etano atitto trino dehi deho samadbhavano janmavittu jara dukshair vimukto amritamasnuti gunan etano atitto trino dehi deho samadbhavano janmo mrittu jara dukshair vimukto amritamasnuti si arjunvacho kair lingai strino gunan etano atito bhavati prabhu se arjunvacho kair lingai strino gunano etano atito bhavati prabhu kimacharaha katanchaitan strino gunano ativartate si bhagavan vacho prakasam cha pravrittin cha mohomeva cha pandava na deshti sampravrittvani na nivrittvani kankati udasino badasino gunairjo na vichallate gunavartanto iti eva jo avatishtati nengati
Samo dukcho sukha sasthaha Samo lustasmo kanchanaha Tullo priya priyo dhirahas tullo nindatmo sangstutihi Manapumanayohas tullyahas tullo mitvari pakshayoho Sarvarambha paritvagi gunatitaha sauchati mancho jo abhyabhicharena bhakti yogena sevati sa gunano samatitvaitano brahma bhuyaya kalpate brahmano hi pratishta aham amritasya abhayasya cha shashatasya cha dharmasya sukha svaikantikasya cha om tatsat iti srimad bhagavad gita su upanishasu brahma vidyayam yoga shastri sri krishna arjuna sangvadi gunatrayo vibhaga yoga namo chaturdasho adhyayah samaptah Ato Srimad Bhagavad Gitasu Upanishatsu Panchodaso Dhyayah Prarambha Sri Purushottama Yoga Sri Bhagavan Vacha Urdhamulam Adhaswakham Asatyam Prahurabhayam Chandansi Yasaparanani Yastam Vedasa Vedavit Adhascha Urdham Pashitastasya Sakha Guno prabhidha brisayo pravalaha adhascho mulani onu santatani karmanu bandhini manushaloke adhascho ordham pasitastasya sakha guno prabhidha brisayo pravalaha adhascho mulani onu santatani karmanu bandhini Manushaloke Na rupam asheha tathopalabhate Nanto na chadirna cha sampratishtha Asatthamenam su virudamulam Asanga sastrena direna chitva Tataho padam tat parimargitabhyam Yasmin gata na nivartanti buyaha Tamiva chaddam purusham prapaddi yataho prabhritti pasita purani niramano moha jito sangadosha adhatto nitya vinivitta kamaha dandoir vimuktaha sukadukcho sangair gacchanti amuraha padamabhayam tat Na tad bhasati suryo, na sasanko na pavakaha, jadgatva na nivartanti, tadhyamo paramamamo, mamaivangso jiva loke, jiva bhutaha sanatanaha, mano shasthani indriyani, prakritisthani karshati, sariram jad avapnati, Jachapi utkramati shvaraha grihitvaitani sangyati bayur gandhya nivasayat sotram chakshuhus parsanancha rasanam ghranamevacha adhishtayo manaschayam visayanupo sevati utkramantam sthitam vapi bhunjanam va gunanitam vimura nanu pashvanti pashvanti jnana chakshishah utkramantam sthitam vapi bhunjanam va gunanitam vimura nanu pashvanti pashvanti jnana chakshishah jatanto yoginas chainam Pashyanti atmani avasthitam Yatanto yopi akritatmano
नैनं पश्यन्ति अचेतसः जदादित्यगतं तेजो जगद्भासयति अखिलं जच्चन्द्रमसी जच्चाग्नौ तत्तेजो विद्धि मामकं गामा विश्वो च भूतानि धारयामि अहम् ओजसा पुष्णामि चौषधीः सर्वः सोमो भूत्वा रसात्मकः अहम् वैश्वानरो भूत्वा प्राणीनां देहमाश्रितः प्राणाप्राणसमायुक्तः पचामि अन्यं चतुर्विधं सर्वस्य चाहं हृदि सन्निविष्टो मत्तः श्रुतिर्ज्ञानम् अपोहनञ्च वेदश्च सर्वैरहमेव विद्यो वेदान्तोक्त वेदभिदेव चाहम् दौ इमौ पुरुषौ लोके खरश्चाक्षरैव च क्षरः सर्वाणि भूतानि कुटस्थो अक्षर उच्यते उत्तमः पुरुषस्तु अन्यः परमात्मेति उदाहृतः जो लोकत्रयमाविश्यो विभोर्ति अव्ययो ईश्वरः यस्मात् क्षरम् अतीतो अहम् अक्षरात् अपि चोत्तमः ततोऽस्मि लोके वेदे च प्रथितः पुरुषोत्तमः जो माम् एवम् असम्मूढो जानाति पुरुषोत्तमम् स सर्वविद् भजति माम् सर्वभावेन भारत इति गुह्यतमं शास्त्रम् इदम् उक्तं मया नघ एतद् बुद्ध्वा बुद्धिमानो सत्कृतोकृतश्च भारत ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायं योगो शास्त्रे श्रीकृष्णार्जुनसंवादे पुरुषोत्तमो योगो नाम पञ्चोदशोऽध्यायः समाप्तः अथो श्रीमद्भगवद्गीतासु उपनिषत्सु षोडशोऽध्यायः प्रारम्भः दैवासुरसम्पद्विभागयोगः श्रीभगवान् उवाच अभयं सत्यो संशुद्धिर् ज्ञानयोग व्यवस्थितिः अभयं सत्तो संशुद्धिर् ज्ञानयोग व्यवस्थितिः दानं दमश्च यज्ञश्च श्रद्धायस्तप आर्जवम् अहिंसा सत्यम् अक्रोधस्त्यागः शान्तिरपैषणं दया भूतेषु अलोलुपतं मार्दवं ह्रीरचापलं तेयः क्षमाधृतिः शौचम् अद्रोहो नातिमानिता तेयः क्षमाधृतिः शौचम् अद्रोहो नातिमानिता भवन्ति सम्पदं दैवीम् अभियातस्य भारत दम्भोदर्पो अभिमानश्च क्रोधः पारुष्योमेव च अज्ञानं चाभियातस्य पार्थो सम्पदम् आसुरीं दैवी सम्पद्विमोक्षाय निबध्नाय असुरीमता मा शुचः सम्पदं दैवीम् अभियातोऽसि पाण्डव दौ भूतो सर्गौ लोके अस्मिन् दैवो असुरो एव च दैवो विस्तारशः प्रक्त आसुरं पार्थो मे शृणु प्रवृत्तिञ्च निवृत्तिञ्च जनान विदुरासुरः न शौचं नापि चाचारो न सत्यं तेषु विद्यते असत्यम् अप्रतिष्ठं ते जगदाहुरणीश्वरम् अपरस्परसम्भूतं किमन्यत् कामहैतुकम्
etam drishtim avastabhyo nashtatmano alpo buddhayo etam drishtim avastabhyo nashtatmano alpo buddhayo prabhavanti ugro karmanah khayayo jagato ahitah kamam asritto duspuram dambho mano madanitah mohat grihitvashat grahano pavartante asuchi pratah kamam asritto duspuram dambho mano madanitah mohat grihitvashat grahano pravartante asuchi pratah Chintam aparimyancha pralayantam upasritah Chintam aparimyancha pralayantam upasritah Kamopo bhogo parama etavat iti nischitah Asapaso shatirvadhya kamakrodho parayanah Ihanti kamo bhogartham annayeno artho sanchayan idam addo maya labdham imam prapse manuratham idam asti idam opi me bhavishvati punordhanam asau maya hataha shatrur hanishvecha parano opi ishvaro aham bhogi Siddho aham balavan sukhi Addo avi jano banasmi Ko anno asti sadrisho maya Jakshe dashami modisho Iti agyano vimohitaha Aneko chitto vibranta Mohojalo samabritaha Prasaktaha kamo bhogesu patanti narakeyasu chau Atmo sambhavitaha stabdha dhano mano madannitaha Jajante namo yogaiste dambhena vidhipurvakam Ahankaram balam darpam kamam krodhancha sanshritaha Mamatmo parodeheshu Pradishanto abhasuyakaha Tano aham dishataha kurano Sangsareshu naradhamano Khipami ajasram Asubhan asurishu eva jonisu Asurim janim apanya Muda janmani janmani Mama prapayvakanteyo Tato yanti adhamam gatim Trividham Narakashedam dvaram nasanam atmanah kamah krodah statha lovah tasmadi tatrayam tajit etoir vimuktah kuntiyo tamo dari strivir narah acharatyatmanah sriyah statu yati paramgatim Yah sastro vidhim srijya vartati kamo charatah na sa siddhim avapnoti na sukham na paramgatim tasma sastro pramananti karja karja vyavasthitau gatya sastro vidhinoktyam karma kartum miharhasi om tatsat iti simad bhagavad gitasu upanishatsu Brahma Vidyayam Yoga Sastre Sri Krishna Arjuna Sangvade Daivasura Sampada Vibhaga Yoga Namo Sarasodhyayah Samapta Atho Simad Bhagavad Gitasu Upanishatsu Saptodashodhyayah Prarambah Shraddhatrayo Vibhaga Yoga Arjunvacha Sri Arjunvacha Je sastro vidim utsrijyo jajante saddhayan nitaha tesham nishtatu ka krishno satyam maho rajastamaha Sri Bhagavan vacha
त्रिविदा भवति श्रद्धया देहिनां सा सभावजा सात्विकी राजसी चैव तामसीश्चेति त्वां शृणु सत्यानुरूपा सर्वस्य श्रद्धा भवति भारत श्रद्धामयो अयम् पुरुषो जो जो यत्श्रद्धो स एव स सत्यानुरूपा सर्वस्य श्रद्धा भवति भारत श्रद्धामयो अयम् पुरुषो जो यत्श्रद्धो स एव स जजन्ति सत्तिका देवानो जक्षो रक्षांसी राजसहा प्रेतानो भूतो गणांश्चान्ने जजन्ति तमसायनः अशास्त्रो विहितं घोरं तपन्ति ये तपो जनः दम्भ्याहंकार संयुक्तः कामो राग बलान्वितः कर्षयन्तः शरीरस्थं भूतग्रामं अचेतसः मां चैवान्तः शरीरस्थं तानो विद्यासूरो निश्चयानो आहारस्तोऽपि सर्वस्य त्रिविदो भवति प्रियः यज्ञः स्तपोस्तथा दानं तेषां भेदम् इमं शृणु आयुः सत्तु बलारोग्यो सुखप्रीति विवर्धनः रस्या स्निग्धा स्थिरा हृद्या आहारः सत्तिको प्रियः कट्वाम्लो लवनाति उष्णो तीक्ष्णो रुक्षो विदाहीनः आहारा राजसश्रेष्ठा दुःखो शोकामयोप्रदः यातो यामं गतो रसं पूति पर्युषितञ्च यत् उच्छिष्टमोऽपि चामेध्यं भोजनं तमसप्रियम् अफलाकाङ्क्षिभिर्यज्ञो विदिदिष्टो जयिष्यति ज्येष्ठव्यं मे वेति मनः समाधायो स सात्त्विकः अभिसन्धायो तु फलं दम्भ्यार्थम् उपि चैव यत् इज्जति भरतश्रेष्ठो त्वं यज्ञं विद्धि राजसं विधिहीनम् असृष्टान्नं मन्त्रोहीनम् अदक्षिणं श्रद्धाविरोहितं यज्ञं तामसं परिचक्षति देवोद्विजो गुरुप्राज्ञो पूजनं शौचमार्जवम् ब्रह्मचर्यम् अहिंसा च शारीरं तप उच्यते अनुद्वेगकरं वाक्यं सत्यं प्रियोहितं च यत् श्रद्धायाभ्यासन्नं चैव वाङ्मयं तप उच्यते अनुद्वेगकरं वाक्यं सत्यं प्रियोहितं च यत् श्रद्धायाभ्यासनं चैव वाङ्मयं तप उच्यते मनः प्रसादः सौमत्वं मौनमात्मविनिग्रह भावो संशुद्धिरिति एतत् तपो मानसमुच्यते श्रद्धया परया तप्तं तपःस्तत्त्रिविधं नरै अफलाकाङ्क्षिभिर्युक्तै सत्त्विकं परिचक्षते सत्कारं मानपूजार्थं तपोदम्भेन चैव यत् क्रियते तद् इहो प्रत्यं राजसं चलम् अध्रुवं मूढग्राह्येणात्मनो यत् पीडया क्रियते तपः परस्योत्सादनार्थं वा तत्तामसं उदाहितं दातव्यम् इति यद्दानं दीयते अनुपोकारिणे देशे काले च पत्रे च तद्ज्ञानं सत्तिकं श्रितं दातव्यम् इति यद्ज्ञानं दीयते अनुपकारिणे देशे काले च पत्रे च तद्ज्ञानं सत्तिकं श्रितं यत्तु प्रत्युपकारार्थं फलम् उद्दिश्य वा पुनः दीयते च परिक्लिष्टम् तद्यानं राजसंस्कृतम्।
adesho kale jadyanam apatrebhyascha diyate asatkritam avagnyatam tat tamasam udahitam om tat sat iti nirdesho brahmanastri vidhasritaha brahmanastena vedascha yogyascha vihitapura om tat sat iti nirdesho brahmanastri vidhasritaha brahmanastena vedascha yogyascha vihitapura tasmad om iti udahritto Jagyajnana tapah kriyaha pavartanti vidhanuktaha satatam brahma vadinam taditi anavishandhayo phalam yagya tapah kriyaha dano kriyascha vividaha kriyante mokshakankhivi tad iti anavishandhayo phalam yagya tapah kriyaha Dano kriyascha vividaha kriyanti moksho kankivihi sadbhavi sadubhavi cha sad iti etat prajujjati prashasti karmoni tathash sat sabdaha partha jujjati sadbhavi sadubhavi cha sad iti etat prajujjati prashasti karmoni तथा शब्द पार्थो जुज्यते यज्ञे तपसि दाने च स्थितिहि सद इति चोच्यते कर्म चैव तद अर्थीयम् सद इति एवाविधीयते अशुद्धया हूतं दत्यं तपः स्तप्तं कृतं च यत् Asat iti ucchate partho na cha tat pretto na iho Om tat sat iti Srimad Bhagavad Gita su upanishat su Brahmo vidyayam yogo shastre sikishna arjuna sangvade shodhatrayo vibhaga yoga namo saptodasho dhaya samaptaha अथो श्रीमद् भगवद् गीतासु उपनिषत्सु अष्टादशो अध्यायः प्रारम्भः मोक्षो संन्यासयोगः श्री अर्जुन उवाच संन्यासस्य महाबाहो तत्त्वमिच्छामि वेदितुं त्यागस्य च ऋषिकेशो पृथक् केशी निषूदनो श्री भगवान् उवाच कम्मानं कर्मनन्यासं सन्यासं कवयो विदुः सर्वकर्म फलत्यागं प्राहुस्त्यागं विचक्षणः त्याज्यं दोषोवद् इति एके कर्म प्राहुर्मनीषिणः योग्यज्ञानोत्तपः कर्म न त्याज्यम् इति चापरे निश्चयं शृणु मे तत्रो त्यागे भरतो सत्तमो त्यागो हि पुरुषो व्याघ्रो त्रिविधः संप्रकृतितः योग्यज्ञानो तपः कर्मो न त्याज्यं कार्यमेव तत् यज्ञोद्यानं तपश्चैव पावनानि मनीषिणम् एतानि योऽपि तु कर्माणि संयम त्यक्त्वा फलानि च कर्तव्यानीति मे पार्थो निश्चितं मतमुत्तमं नियतस्य तु संन्यासः कर्मणो नोपपद्यते मोहात्तस्य परित्यागः तामसः परिकीर्तितः दुःखम् इति एव यत् कर्म कायोक्लेशो भयात्तजेत् सकृत्वा राजसं त्यागं नैव त्यागफलं लभेत् कार्यम् इति एव यत् कर्म नियतं क्रियते अर्जुन
संयम त्यक्त्वा फलं चैव स्वत्यागः स्वात्तिको मतः न देष्टि अकुशलं कर्म कुशले नानुसज्जते त्यागी सत्यो समाविष्टो मेधावी छिन्न संशयः न हि देहो भृता सख्यं त्यक्तुं कर्माणि अशेषतः यस्तु कर्म फलत्यागी सत्यागी इति अविधीयते अनिष्टमिष्टं मिश्रं च त्रिविधं कर्मणः फलं भवति अत्यागीनां प्रेत्यो न तु संन्यासीनां क्वचित् पञ्चैतानि महाबाहो कारणानि निबोध मे सांख्ये कृतान्ते प्रोक्तानि सिद्ध हि सर्वो कर्मणाम् अधिष्ठानं तथा कर्ता करणञ्च पृथग्विधं विविधाश्च पृथक्चेष्टा दैवं चैवात्रो पञ्चमं शरीरवाङ्मनोभिर्यत् कर्म प्रारोभते नरः न्याय्यं वा विपरीतं वा पञ्चैते तस्य हेतवः तत्रैवं सति कर्तारम् आत्मानं केवलं तु य पश्यति अकृतबुद्धित्वात् स पश्यति दुर्मतिः यस्यो नाहङ्कृतो भावो बुद्धिर्यस्यो न लिप्यते हत्वापि स इमान् लोकान् न हन्ति न निबध्यते ज्ञानं गेयं परिज्ञाता त्रिविधा कर्मचोदना करणं कर्म कर्तेति त्रिविधः कर्मसङ्ग्रह ज्ञानं कर्म च कर्ता च त्रिधैव गुणभेदतः प्रच्यते गुणो संख्याने यथावत् श्रृणु तानियोपि सर्वभूतेषु जेनैकं भावम् अव्ययोमिक्षते अविभक्तं विभक्तेषु तज्ज्ञानं विद्धि सात्विकं पृथकत्वेन तु तज्ज्ञानं नानाभावानो पृथग्विधानो वेत्ति सर्वेषु भूतेषु तज्ज्ञानं विद्धि राजसं यत्तु कृष्णो वदेकस्मिन् कार्ये सक्तम् अहेतुकम् अतत्त्वार्थवत् अल्पञ्च तत्तामसम् उदाहितम् नियतं सङ्गोरहितम् अरागद्वेषतः कृतम् अफलो प्रेप्सुणा कर्म यत्तत्सत्तिकमुच्यते यस्तु कामेप्सु न कर्म साहङ्कारेण वा पुनः क्रियते बहुलायासं तत्राजसम् उदाहृतम् अनुबन्धं क्षयं हिंसाम् अनवेक्षो च पौरुषं मोहादारभ्यते कर्म यत्तत्तामसमुच्यते मुक्तो सङ्गो अनहङ्वादी धृत्युत्साहो समन्वितः सिद्धि असिद्धो निर्विकारः कर्ता सात्विक उच्यते रागी कर्म फले सूर लुब्धो हिंसात्मक असुचि हर्षो शोकान्वितः कर्ता राजसः परिकीर्तितः रागी कर्म फलेप्सूर लुब्धो हिंसात्मक असुचिः हर्षो शोकान्वितः कर्ता राजसः परिकीर्तितः अयुक्तः प्राकीतः स्तब्धः षठो नैष्कृति को अलसः अयुक्तः प्राकीतः स्तब्धः षठो नैष्कृतिक अलसः विषादी दीर्घसूत्री च
कर्ता तामस उच्यते बुद्धेर्भेदं धृतश्चैव गुणतस्त्रिविधं शृणु प्रच्योमानं अशेषेण पृथकत्वेन धनंजयो प्रवृत्तिंच निवृत्तिंच कार्याकार्ये भयाभये बंध्यं मोक्षंच या वेत्ति बुद्धिः सा पार्थो सात्त्विकी जया धर्मं अधर्मंच कार्यंच कार्यमेव च अयोथावत् प्रजानाति बुद्धिः सा पार्थो राजसी अधर्मं धर्मं इति या मन्नति तमसावृता सर्वार्थानो विपरीतांश्च बुद्धिः सा पार्थो तामसी धृत्ता जया धारयति मनः प्राणेन्द्रियक्रियः योगेन व्याभिचारिणा धृतिः सा पार्थो सात्त्विकी जया तु धर्मकामार्थानो धृत्वा धारयति अर्जुनो प्रसंगेन फलाकांक्षी धृतिः सा पार्थो राजसी यया स्वप्नं भयं शोकं विषादं मदमेव च न विमुञ्चति दुर्मेधा धृतिः सा पार्थो तामसी सुखं तु इदानीं त्रिविधं श्रीनु मे भरतर्षभ अभ्यासाद् रमति यत्रो दुःख्यान्तञ्च निगच्छति यत्तदग्रे विषमिव परिणामे अमृतोपमं तत्सुखं सात्त्विकं प्रोक्तम् आत्मबुद्धिप्रसादजं विषयेन्द्रियसंयोगाद् यत्तदग्रे अमृतोपमं परिणामे विषमिव तत्सुखं राजसंसृतम् यदग्रे चानुबन्धे च सुखं मोहनमात्मनः निद्रालस्यो प्रमादथ्यं तत्तामसम् उदाहितं न तदस्ति पृथिव्यां वा दिवि देवेषु वा पुनः सत्यं प्रकृतिजैर्मुक्तं यदेभिः सात्त्रिभिर्गुणैः ब्राह्मण क्षत्रियो वीशां शूद्रानाञ्च परन्तप कर्माणि प्रविभक्तानि स्वभाव प्रभवैर्गुणैः समो दमः तपो शौचं क्षान्तिरार्जवमेव च ज्ञानं विज्ञानमस्तिक्यं ब्रह्मकर्म स्वभावजं शौर्यं तेजधितिर्दाक्ष्यं युद्धे चापि अपलायनं दानं ईश्वरभावञ्च खत्रं कर्म स्वभावजं कृषि गौरक्षो वाणिज्यं वैश्यकर्म स्वभावजं परिचार्यात्मकं कर्म शूद्रस्वापि स्वभावजं स्वे स्वे कर्मणि अभिरतः संसिद्धिं लभते नरः स्वकर्म निरतः सिद्धिं यथा विन्दति तत्सृणु यतो प्रवृत्तिर्भूतानां जेनो सर्वमिदं ततं स्वकर्मणा तम् अभ्यर्च सिद्धिं विन्दति मानव यतो प्रवृत्तिर्भूतानां जेनो सर्वमिदं ततं स्वकर्मणा तम् अभ्यर्च सिद्धिं विन्दति मानवः श्रेयानो सधर्मविगुणः परधर्मात् सनुष्ठितात् स्वभावनियतं कर्म कुर्वन्नाप्नोति किल्विषं सहजं कर्म कौन्तेयो सदोषम् ओपी न त्यजेत् सर्वारम्भा हि दोषेण धूमेनाग्निरिवावृतः अशक्तबुद्धिः सर्वत्र जीतात्मा विगतस्प्रियः नैष्कर्मसिद्धिं परमां सन्न्यासेनाधिगच्छति सिद्धिं प्राप्तो यथा ब्रह्म
तथाप्नोति निबोधमे समासेन्नैव कन्तेयो निष्ठा ज्ञानस्सो यापरा बुद्ध्या विशुद्धया युक्तो धृत्वात्मनं नियम्मच शब्दादीन विषयांस्त्यक्त्वा रागदेशो बुदस्यच विविक्तो सेवी लघ्वासी यतो वाक्कायमानसः ध्यानयोगपरो नित्यं वैराग्यं समुपाश्रितः अहंकारं बलं दर्पं कामं क्रोधं परिग्रहं विमुच्यो निर्ममः शान्तो ब्रह्मभूयाय कल्पते ब्रह्मभूतः प्रसन्न्यात्मा न शोचति न काङ्क्षति समः सर्वेषु भूतेषु मद्भक्तिं लभते परां भक्त्या मम अभिजानाति जावानो यश्चास्मि तत्ततः ततो मम तत्त्वतो ज्ञात्वा विशत्वे तदनन्तरं सर्वकर्माणि अपि सदा कुर्वानो मद्व्यपाश्रयः मत्प्रसादाद् अवाप्नोति शाश्वतं पदमाभयम् चेतसा सर्वकर्माणि मयि संन्यासो मत्परः बुद्धियोगमुपाश्रित्यो मच्चित्तः सततं भवो मच्चित्तः सर्वदुर्गाणि मत्प्रसादात्तरिष्यसि अथो चित्तम् अहंकारात् न स्रस्योषि विनक्षसि जदहंकारमाश्रित्य न यत्सो इति मन्नसि मिथ्वैषो व्यवसायास्ते प्रकृतिस्त्वं निजोक्षति स्वभावोज्येन कुन्तेयो निबद्धसेन कर्मणा कर्तुं नेच्छसि यत् मोहात् करिष्यसि अवशोऽपि तत् ईश्वरः सर्वभूतानां हृद्देशे अर्जुन तिष्ठति भ्रामयन् सर्वभूतानि जन्तारूढानि मायया तमेव शरणं गच्छो सर्वभावेन भारतो तत्प्रसादात् परां शान्तिं स्थानं प्राप्सोऽसि शाश्वतम् इति ते ज्ञानम् आख्यातं गुह्याद्गुह्यतरं मया विमिश्रैतत् अशेषेण यथेच्छसि तथा कुरु सर्वगुह्यतमं भूयः शृणु मे परमं वचः इष्टयोऽसि मे दृढमिति ततो वक्ष्यामि ते हितम् मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु मामे वैश्योऽसि सत्यं ते प्रतियाने प्रियो योऽसि मे सर्वधर्मान् परित्याज्यो मामेकं शरणं व्रजो अहं त्वां सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः इदं ते न तपस्कायो न भक्तायो कदाचन न चाशुश्रुवे वाच्यं न च मां जो अभ्यसूयति ज इमं परमं गुह्यं मद्भक्तेषु अभिदास्यति भक्तिं मयि परं कृत्वा मामे वैष्यति असंशयः न च तस्मात् मनुष्येषु कश्चित् मे प्रियकृत्तमः भविता न च मे तस्मात् अन्नः प्रियोत्तरो भुवि अध्येष्यति च य इमं धर्मं संवादम् आवयोः ज्ञानो योग्येन तेनाहम् इष्टः स्वम् इति मे मतिः श्रद्धावान् अनुसृयस्य शृण्वादोऽपि जो नरः सोऽपि मुक्तः शुभान् लोकान् प्राप्नुयात् पुण्यकर्मणां क्वचिद् एतत् श्रुतं पार्थो त्वयैकाग्रेण चेतसा क्वचिद् अज्ञानसंमोहो
pranastasti dhananjayo si arjunvacho nasto moho sritir labdhya tat prasadat mayachuto stito yasmi gato sandeho karishe vachanam tabo sanjayuvacho iti aham vasudevasyo parthasyo cha mahatmanah sangvadam imam asraushad adbhutam romoharshanam vyaso prasadat srutavane tad guhyam aham param yogam yogeshwarat krishnat sakshad kathayatoho swayam rajan sanskritto sanskritto sangvadam imam adbhutam kesavarjunayoho punyam hrishvami chap muhurmuho tachya sanskritto sanskritto rupam atvadbhutam harehe vismayu me mahan rajan hrishvami chap punaha punaha yatro yogeshwaro krishna yatro parto dhanuddharaha tatro sir vijayo bhutir dhruva nitir matir mamo om tat sat iti simad bhagavad gitasu upanishatsu brahma vidvayam yoga shastri sikisna arjuna sangvadi moksho sanyasa yoga namo ashtadaso dhyayah samaptah atho samad bhagavad gita mahatam gita sastam idam punnam ya patet prayato pumano vishnoh padam avapnoti bhayo soka divarjitah gita vyadhyayan silasya pranayamo parasacha naivo santihi papani purvajanmo kritani cha malo nirmochanam pungsam jalasnanam dine dine sakit gitambo sisnanam sangsharmala nasanam gita sugita kartavya kimannai shastavistarvai ya swayam padmanavasyo mukho padmad vinisrita bharatamrita sarvasyam vishnurvaktad vinisritam gita gangodakam pitva punarjanmo navidvati sarvopo nishadi gavo dugdha gopalanandanah partho vatsah sudirbhokta dugdham gitamritam mahat ekam shastram devake putra gitam eko devo devake putra evo eko mantrahastasya namani jani karmapyekam tasyo devasya seva ekam shastram devaki putra gitam eko devo devaki putra eva eko mantrahastasya namani jani karmapyekam tasyo devasya seva